श्री यति राजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने तापहारिणे श्री गुरुभ्यो नमः। वासुदेवं रमाकांतं नत्वा लौगाक्षि भास्करः कुरुते जैमिनि नये प्रवेशाय अर्थसंग्रहम्। अद्य इदानीं अधिकार विधिः निरूपणीया। ततः पूर्वं काचन शंका कैश्चित् कृता, तद् विषये उच्यते। शंका नाम नहि निन्दा न्यायः इति मया कदाचित् उक्तमासीत्। नहि निन्दा न्यायो नाम कः इति काचन जिज्ञासा कृता विद्यते। तद् उच्यते, यत्र विहिते विषये निन्दा श्रूयते तत्र निन्दायाः निन्दायां तात्पर्यं नास्ति, किन्तु विहितस्य स्तुतावेव तात्पर्यम् इति उच्यते। अथवा विहितसंबंधिनः अन्यस्य स्तुतौ तात्पर्यम् इत्युच्यते। पुनः वदामि, विहितविषये अथवा निर्दुष्टे विषये निर्दुष्टत्वं कथं ज्ञायते? विहितत्वादेव ज्ञायते। तादृशे निर्दुष्टे विषये या निन्दा श्रूयते वेदादिषु, तया निन्दया तस्य अपकर्षो न गम्यते, किन्तु तत्सम्बन्धिनः अन्यस्य उत्कर्षो गम्यते इति। एतस्य उदाहरणानि बहूनि सन्ति। स्थाणुरयं भारहारः किल आसीत्, अधीत्य वेदं न विजानाति योर्थम् इति निरुक्तकारेण काचन निन्दा उत्थापिता। निन्दायाः एवं वाच्यार्थो वर्तते, यः पुरुषः वेदं अधीत्य तस्य अर्थं न जानाति सः स्थाणुतुल्यः, केवलं भारं वहति, न किञ्चित् प्रयोजनमस्ति इति निन्दायाः वाच्यार्थः। अनया निन्दया आपाततः किं भाति? यदि वेदः पठ्यते तर्हि अर्थोऽपि ज्ञातव्यः। यदि अर्थज्ञानाय उपायो नास्ति अथवा उद्यमो न कर्तुं शक्यते, तदपेक्षया वरं शब्दस्याप्यध्ययनं मास्तु इति। शब्दस्याप्यध्ययनं मा भूत्, यतोहि वेदशब्दान् अधीत्य, वेदवाक्यानि अधीत्य यदि अर्थं न जानाति तर्हि सर्वात्मना तत् व्यर्थम् इति आपाततः अस्याः निन्दायाः अभिप्रायः प्रतीयते। तथा च अर्थज्ञानसमर्थेनैव वेदाध्ययनाय उद्यमः कर्तव्यः इति अर्थः आपाततः प्रतीयते। परन्तु तादृशे अर्थे अस्य वाक्यस्य तात्पर्यं नास्ति, यतोहि वेदवाक्यान्यधीत्य यः अर्थं च जानाति तस्य महान् उत्कर्षो वर्तते इत्यत्र नास्ति सन्देहः। तथापि यद्यर्थं ज्ञातुं न प्रभवति तदानीमपि शब्दज्ञानाय यत्नः क्रियते इत्येतत् व्यर्थं न इति तु अस्माभिः मानान्तरेण ज्ञातमस्ति। यतोहि शब्दज्ञानायैव प्रथमतः उद्यमः कर्तव्यः
इत्येव अस्माकं शिष्टाचारः संप्रदायश्च वाक्यानि च तदनुगुणानि वर्तन्ते। तस्मात् केवलं शब्दज्ञानं नैव निन्द्यं भवति, अर्थज्ञानशून्यमपि शब्दज्ञानं नैव निन्द्यं भवति, किन्तु तदपि स्तोतव्यमेव भवति। यः अर्थमपि जानाति तस्य तु उत्कर्षातिशयमात्रम् इति। एवञ्च अयं न हि निन्दान्यायेन स्तुतिः इति वक्तव्यम्। इदं न हि निन्दान्यायेन इदं वाक्यं किं करोति? अर्थज्ञानस्य स्तुतिं करोति इति। न हि निन्दा निन्दितुं न हि निन्दा विहितं निन्दितुं प्रवर्तते, किन्तु विहितसम्बन्धिनम् अन्यं स्तोतुम्। न हि निन्दा विहितं निन्दितुं प्रवर्तते, विहितं वेदाध्ययनं तत् शब्दमात्राध्ययनमपि तन्निन्दितुं न प्रवर्तते विधिः, निषेधवाक्यं। किन्तु तत्सम्बन्धिनः अर्थज्ञानस्य अतिशयम् उक्त्वा अर्थज्ञानं स्तोतुं प्रवर्तते इति इयं न हि निन्दान्यायेन स्तुतिः इति स्वीक्रियते। एवंविधाः बहवः सन्दर्भाः वर्तन्ते। सुभाषितान्यपि तादृशानि बहूनि उपलभ्यन्ते। कौमुदी यदि कण्ठस्था वृथा भाष्ये परिश्रमः इत्युच्यते। इदं श्रुत्वा किम् अस्माभिः निश्चीयते? भाष्यपरिश्रमः व्यर्थः इति कस्यचित् मतमस्ति इति वा? एवं तु नास्ति। कौमुद्यध्ययनं प्रशस्तम् इत्यत्र तात्पर्यम्। एवञ्च भाष्याध्ययनम् अवश्यकर्तव्यत्वेन साम्प्रदायिकैः अनुष्ठीयमानमस्ति, व्याकरणभाष्याध्ययनं महाभाष्याध्ययनम् इत्येतत्। न केवलं तत्, महाभाष्याध्ययनेन यादृशी व्युत्पत्तिर्जायते तादृशी कौमुदीमात्राध्ययनेन न भवति इत्यपि ज्ञायते। अस्यां स्थितौ कौमुदी यदि कण्ठस्था भाष्यपरिश्रमो व्यर्थः इति वक्तुं शक्यते वा? तस्माद् अयं किं भवति? न हि निन्दा न्यायेन स्तुतिः। एतादृशनिन्दाः शतशः अस्माकं स्मृतिग्रन्थेषु पुराणेषु च अन्यत्र च उपलभ्यन्ते। तत्र सर्वत्र एतादृशन्यायाः सञ्चारणीयाः, अन्यथा ग्रन्थतात्पर्यं नैव अवगन्तुं शक्यते। सर्वत्र सर्वत्र तस्य उदाहरणानि सुलभानि भवन्ति। यथा इदानीं मन्वादिस्मृतिषु मनुस्मृतिमेव गृह्णीमः। तत्र स्त्रीणां निन्दा वर्तते इति केचन कोलाहलं कुर्वन्ति। तेषां कोलाहलं वारयितुं किं प्रायेण किं क्रियते कैश्चित् इत्युक्ते, तथा न स्त्रीणां स्तुतिरपि मनुना कृता वर्तते इति कानिचित् वाक्यानि केचन प्रदर्शयन्ति। समीचीनं। यत्र नार्यस्तु पूज्यन्ते इति वर्तते, तस्मात् स्त्रीणाम् आदरोऽपि तेन कृतः अस्ति। अत्र परन्तु अत्र पश्यन्तु, मनुना स्त्रीणाम् आदरः कृतः इत्येतावता निन्दावचनं पारयितुं शक्यते वा? निन्दा तेन कृता किल इत्युक्ते आदरोऽपि कृतः खलु इति न उत्तरं। निन्दा कृता इत्यस्य किं तात्पर्यमिति वक्तव्यं। तत्र वस्तुगत्या निन्दायां वा स्तुतौ वा उभयत्रापि तात्पर्यं नास्ति तस्य ग्रन्थकारस्य। निन्दायामपि तात्पर्यं नास्ति, स्तुतावपि तात्पर्यं नास्ति। यतोहि तत् निन्दार्थं वा स्तुत्यर्थं वा आगतो ग्रन्थो न, किन्तु धर्मं विधातुम् आगतो ग्रन्थः। तस्मात् धर्मविधिकाले एतादृशानि वाक्यानि प्रयुज्यन्ते। इमानि अर्थवादवाक्यानि इति ये ज्ञातुं प्रभवन्ति तेषां तत्र न कोऽपि मनक्लेशो जायते। ये तत्र अर्थवादं विधिञ्च विवेचयितुं न प्रभवन्ति तेषामेव सर्वत्र मनक्लेशाः भवन्ति। अस्माकं प्राचीनग्रन्थानाम् अध्ययनरीतिः अवगन्तव्या अस्ति। सा तत्र विद्यमानं परित्यज्य कथञ्चित् ग्रन्थकारस्य न्यायीकरणाय किमपि उच्यते इति न, सा शैली वर्तते। ग्रन्थकारस्य संरक्षणाय अस्माभिः किमपि परिकल्प्यते इति तु न मन्तव्यम्। यतः वेदमारभ्य प्रवृत्तानां साम्प्रदायिकग्रन्थानां सा रीतिरस्ति, सा कश्चन रीतिविशेषः। तत्र निन्दापि उपलभ्यते, स्तुतिरपि उपलभ्यते, उभयत्रापि तस्य तात्पर्यं नास्त्येव। यतः स्तुतिप्रदर्शनेन प्रयोजनं नास्ति, यतः स्तुतावपि तात्पर्यं नास्ति। किमर्थं स्तुतिः तेन कर्तव्या? तस्मात् निन्दा वा भवतु स्तुतिर्वा भवतु, तत्र तात्पर्यम् अन्यत्र वर्तते इत्येव सर्वत्र इयं रीतिः अनुसन्धेया भवति। अन्यथा कुत्रापि ग्रन्थतात्पर्यं
नैव अस्माभिः अवगन्तुं शक्यते तस्मात् कः तत्र तात्पर्यवद्वाक्यं किं तत्र तत्र तात्पर्यवद्वाक्यं किं तत्र तत् शेषभूतं वाक्यं तस्य कुत्र कीदृशं तात्पर्यं कीदृशी च शैली इत्येतत् सर्वं नियता वर्तते तदर्थमेव अस्माकं मीमांसान्यायाः उपयुज्यन्ते तादृशीं सांप्रदायिकीं पद्धतिमनुसृत्य ये पठन्ति तेषां तत्र कोऽपि क्लेशो नानुभूयते इति तु अनुभवसिद्धं तस्मात् एतादृशस्थले एवम् अवगन्तव्यमिति प्रका मध्ये प्रसङ्गात् सूचयामि तावदेव अनन्तरम् इदानीं ग्रन्थव्याख्यानात् पूर्वम् इदमेकं ह्यः स्वामिपादैः इदं पृष्टमासीत् उपाकरणं नाम किम् इति एकं पृष्टं तद् मया स्पष्टतया नोक्तं मया किमुक्तम् इत्युक्ते केषाञ्चित् कर्मणां समूहो वर्तते तत्र इति उक्तं तत् सत्यमेव कर्मणां समूहो वर्तते मया मम तु अकस्मात् तत्र तेषु कर्मसु वस्तुतः उपाकरणमिति शब्देन कः अंशः ग्राह्यः इत्यत्र कश्चित् सन्देहो जातः तस्मात् मया न स्पष्टीकृतम् अनन्तरं याज्ञिकग्रन्थो दृष्टः तत्र एवं वर्तते वस्तुगत्या उपाकरणमिति शब्देन स्पर्शः उच्यते परन्तु केवलं स्पर्शमात्रं क्रियते इति न तत्र याज्ञिकैः प्लक्षशाखां गृहीत्वा तत्र दर्भतृणानि योजयित्वा तत्र मन्त्रः मन्त्रम् उक्त्वा तत्र किञ्चित् आगमनविशेषो वर्तते तत् कृत्वा तस्य स्पर्श क्रियते एवं रीत्या तस्य अनुष्ठानक्रमो वर्तते तादृशविषयेषु तद्दृष्ट्वा एव अवगन्तव्यम् अस्माभिः प्रायेण एवम् अभ्यासः कृतः अध्ययनकाले एतादृशशब्दान् श्रुत्वा श्रुत्वा अभ्यासं कृत्वा तत् किं नाम उपाकरणं किं नाम नियोजनम् इत्यपि अज्ञात्वा शास्त्रं पठ्यते आरम्भे एवं सः युज्यते वा न वा परन्तु एवम् अभ्यासो जातः अनन्तरं जिज्ञासा भवति एतत् सर्वं किं भवति पश्चात् गत्वा यज्ञशालायां गत्वा प्रयोगः दृष्टः मयापि दृष्टः परन्तु कदाचित् स्मर्यते कदाचित् न स्मर्यते इति स्थितिर्भवति यतोहि अभ्यासः अनुष्ठानाभ्यासो नास्ति इति कृत्वा यत्र सन्देहो भवति तत्र याज्ञिकग्रन्थान् दृष्ट्वा अवगच्छामः कदाचित् याज्ञिकान् पृष्ट्वा अवगच्छामः परन्तु सकृत्वा द्रष्टव्यं तदानीमेव पठित्वापि ग्रन्थं पठित्वापि तदा एव अस्माभिः अवगन्तुं शक्यते इति स्थितिरस्ति अस्तु नाम इदानीम् अग्रे निरूपयिष्यामि अद्य किञ्चित् सन्देशः दृष्टः पशोः स्पर्शः क्रियते वा इति सत्यं पशोः प्लक्षशाखया संयोजितैः तृणैः स्पर्श क्रियते तदेव उपाकरणमित्यनेन उच्यते इति मया उक्तम् कौमुदी यदि कण्ठस्था वृथा भाष्ये परिश्रमः कौमुदी यद्यकण्ठस्था वृथा भाष्ये परिश्रमः इति पूर्णं वाक्यं तैः उद्धृतं तत् सत्यमेव तत्र कौमुदी यद्यकण्ठस्था वृथा भाष्ये परिश्रमः इति किञ्चित् न्याय्यं वर्तते कौमुद्यध्ययनात् पूर्वं भाष्ये परिश्रमः वृथा भवति इति तत्र कौमुद्यध्ययनम् इत्यत्रापि मुख्यः वाच्यार्थो न विवक्षितः कौमुद्यां यादृशी रीतिः वर्तते तादृश्यां रीत्याम् अध्ययनम् इत्यत्र तात्पर्यम् यतोहि अन्यथा किं स्यात् कौमुदीलेखनात् पूर्वं यैः महात्मभिः भाष्याध्ययनं कृतं तत्सर्वं व्यर्थमिति आयाति खलु तस्मात् सर्वांशेन तत्र अर्थवादच्छाया अस्ति एव एतादृशानि सुभाषितपद्यानि सुलभतया अस्माकम् उपलभ्यन्ते तत्र सम्मोहो न कर्तव्यः एवं विधानि पुराणवाक्यानि स्मृतिवाक्यानि सर्वत्र एतादृशी छाया उपलभ्यते तत्र कः अर्थवादः किं तत्र मुख्यार्थकं वाक्यम् इत्येतं निर्णयाय सर्वैरपि महान् उद्यमः कर्तव्यः इत्येतत् केवलं सूचयन् अहम् अद्यतनं पाठं व्याख्यास्यामि इदानीम् अधिकारविधिः पठनीयः पूर्वमेव उक्तं कर्मफलसम्बन्धबोधको विधिः तदेव इदानीं लक्षणमुखेन प्रदर्श्यते कर्मजन्यफलस्वाम्यबोधको विधिरधिकारविधिः कर्मजन्यं यत् फलस्वाम्यं कर्मजन्यं यत् फलम् इति वा अन्वयः कर्तुं शक्यते तस्य स्वाम्यं स्वामित्व कर्मजन्यस्य फलस्य स्वामी अयं भवति कर्मजन्यफलवान् भवति तर्हि यादृशविशेषणविशिष्टेन पुरुषेण क्रियमाणं सत् कर्मजन्यं फलम् अवश्यं भविष्यति तादृशपुरुषेण क्रियमाणा तस्य तादृशस्य पुरुषस्य अधिकारो भवति इति ज्ञायते तदेव उक्तं कर्मजन्यफलस्वाम्यं येन वाक्येन बोध्यते
सः अधिकारविधिः इति यद्यपि अधिकारविधौ सर्वदा सर्वाणि अधिकारिविशेषणानि उपलभ्यन्ते इति न अधिकारो नाम कः इत्युक्ते फलसमानाधिकरणं कर्तृत्वम् अधिकारः इति लक्षणम् उच्यते किमिति फलसमानाधिकरणं कर्तृत्वम् अधिकारः फलं यथा भवेत् तथा कर्मणः आचरणं फलसमानाधिकरणकर्तृत्वं समानाधिकरणं कर्तृत्वं नाम फलं यत्र वर्तते तत्रैव विद्यमानं कर्तृत्वम् एवञ्च कर्तृत्वम् अन्यत्रापि अस्ति मया उक्तं खलु ऋत्विजः अपि कर्तारो भवन्ति यजमानोऽपि कर्ता भवति परन्तु फलवान् कर्ता कः इत्युक्ते यजमान एव न तु ऋत्विजः तस्मात् कर्तृत्वम् अन्यत्रापि अस्ति अतः फलसमानाधिकरणकर्तृत्वम् अधिकारः इति लिखितं लक्षणं तस्मात् फलसमानाधिकरणकर्तृत्वम् अधिकारः इति कथनेनापि किं ज्ञायते इति चेत् फलं यथा स्यात् तथा यः करोति सः अधिकारी इति ज्ञायते तत् फलं यथा स्यात् तथा कर्तुं कः प्रभवति इत्युक्ते वक्ष्यमाणविशेषणविशिष्टः तत्र विशेषणम् एक क्वचित् किञ्चित् विशेषणं भवति अन्यत्र अन्यत् विशेषणं भवति तेषां विशेषणानाम् अस्माभिः अनुगतरूपेण अनुगमः कर्तुं न शक्यते तत्र तत्र अवधेयं भवति अस्मिन् कर्मणि कः अधिकारी अन्यस्मिन् कर्मणि कः अधिकारी इत्येवं कर्मणां विचित्रत्वात् तत्र तत्र अधिकारिणः तत्र तत्रैव अवगन्तव्याः भवन्ति एवञ्च कर्तुः यत् विशेषणं श्रुतिः प्रदर्शयति तादृशविशेषणवान् अधिकारी इति स्वकीयम् अधिकारं ज्ञात्वा एव सः कर्मसु प्रवर्तते मया इत्थं यदि क्रियते तर्हि नूनं फलं भविष्यति इति निश्चित्य खलु कर्म आरम्भणीयं तस्मात् स्वकीयः अधिकारः अवश्यं निश्चेतव्यो भवति इति कर्मजन्यफलस्वाम्यं कर्मजन्यफलभोक्तृत्वं स्पष्टमस्ति स च यजेत स्वर्गकामः इत्यादि रूपः इति कः अधिकारविधिः परार्थं यदि यागश्चेत् कथम् इति एका शङ्का उत्थाप्यते परार्थं यागो नाम किं भवति एवं सम्भवति एवं न सम्भवति इति न युज्यते यतः यागविषये वयं न जानीमश्चेदपि सामान्य वैदिकानि स्मार्ताणि कर्माणि भवन्ति किल तान्त्रिकाण्यपि कर्माणि भवन्ति अनेकविधानि कर्माणि अस्माभिः अनुष्ठीयन्ते कदाचित् अन्यस्य फलाय अन्ये अनुष्ठीयन्ते इति भवति तादृशस्थले कथं भवति इति शङ्का तद्युच्यते यागस्य विषये अपि इदं चिन्तयितुं शक्यं यतोहि इदम् उक्तं सर्वेभ्यः कामेभ्यः दर्शपूर्णमासौ इति वाक्यं वर्तते तर्हि यद्यत् यत्किञ्चित् फलम् अभीप्सितं फलम् उद्दिश्य दर्शपूर्णमास यागप्रयोगः कर्तुं शक्यते इत्यस्ति तर्हि रोगादिनिवृत्त्यर्थं यदि दर्शपूर्णमासप्रयोगः इति मन्यताम् तर्हि यः रोगी वर्तते तेन तु न कर्तुं शक्यते तर्हि तस्य फलमुद्दिश्य अन्यः कश्चित् करोति इति वक्तव्यं तादृशस्थले कथम् इत्युक्ते सत्यं तादृशस्थले तु तादृशं फलं भवत्येव तत्र विशेषविधिः तादृशस्थले आश्रयणीयो भवति सामान्यविधिः कः इत्युक्ते शास्त्रफलं प्रयोक्तरी इत्येकं सूत्रं शास्त्रफलं प्रयोक्तरी शास्त्रफलं नाम शास्त्रेण निर्दिष्टं यत् फलं तत् कस्य भवति इति चेत् यः कर्मणः प्रयोक्ता भवति तस्य भवति इति अयम् उत्सर्गो वर्तते उत्सर्गो नाम अपवादाः अवश्यं भवन्ति इत्यर्थः यः कर्मणः कर्ता तस्यैव फलं नान्यस्य इति उत्सर्गः भवति तस्य अपवादाः भवन्ति अपवादाः इदानीं पितुः फलम् उद्दिश्य पुत्रेण श्राद्धं क्रियते पितुः फलमुद्दिश्य पुत्रेण श्राद्धं क्रियते तर्हि पुत्रेण क्रियमाणस्य श्राद्धस्य अदृष्टद्वारा फलं कस्य भवति इत्युक्ते पितृलोकस्थस्य पितुः भवति तर्हि फलस्य भोक्ता भवति पिता कर्मणः कर्ता भवति पुत्रः अस्मिन् स्थले वैलक्षण्यमागतम् एवमेव पुत्रजन्मनिमित्तीकृत्य यत्किञ्चित् क्रियते पुत्रस्य संस्काराः क्रियन्ते आहिताग्निश्चेत् जातेष्टिः क्रियते अनाहिताग्निश्चेत् जातकर्म क्रियते जातकर्म जातेष्टिः इत्येकं न
इष्टौ अधिकारः कस्य भवति आहिताग्नेरेव भवति तत् अन्यस्य जातकर्म इत्युक्ते स्मार्तं तद् तत्र अन्यस्यापि अधिकारो भवति अस्तु तज्जातेष्टिर्वा भवतु जातकर्म वा भवतु कस्य कृते क्रियते पुत्रस्य फलाय क्रियते पुत्र यः पुत्रं पूतं कर्तुम् इच्छति सः जातेष्टिं करोति जातकर्म इत्युक्ते नित्यं श्राद्ध अकरणे प्रत्यवायो भवति वा इति अवश्यं भवति वृष्ट्यर्थं यागः इत्यपि वर्तते वृष्ट्यर्थं यागो वर्तते कारीर्या वृष्टिकामो यजेत इत्यस्ति तच्च वृष्टिः स्वस्यैव फलं भवितुमर्हति अन्यस्यापि फलं भवितुमर्हति एवञ्च किम् अवगन्तव्यम् एतादृशस्थले इति चेत् तत्र अन्यम् उद्दिश्य यदा क्रियते तदा तस्य फलं तदिष्यते अन्यम् उद्दिश्य कर्तुं विधानं वर्तते वा इति द्रष्टव्यम् यदि अन्यम् उद्दिश्य कर्तुं विधानं वर्तते तदानीम् अन्यम् उद्दिश्य अन्यस्य फलम् उद्दिश्य कर्तुं शक्यते अयं तर्हि कीदृशो भवति इत्युक्ते अयं कर्ता यः भवति सः अधिकारी नास्ति अधिकारी अन्य एव तर्हि तस्य कर्तृत्वं नास्ति किल इत्युक्ते मास्तु फलं यस्य भवति स एव कर्ता इति तु नियमो नास्ति आपाततः इदं लक्षणम् उच्यते इत्येव भवति तत्र इतोपि परिष्काराः कृताः फल फलेच्छा अन्यतरसमानाधिकरणकर्तृत्वम् अधिकारः इति परिष्कारः कृतः इतोपि अग्रेपि परिष्काराः क्रियन्ते एवञ्च परिष्कारास्तु अस्माभिः कर्तुं शक्यन्ते क्लेशो नास्ति स्थितिः इयम् इति अवगन्तव्यं तावदेव तत्र अन्यम् उद्दिश्य यदा अनुष्ठीयते तदा तेन अयं वृतः भवति यः मुख्यः कर्ता यः सः अन्येन वृतः दक्षिणादिना वृतः मदीयकार्याय त्वया इदं कर्तव्यम् इत्येवम् अनुज्ञां कृत्वा आमन्त्रणं कृत्वा आनीतः खलु भवति सः तस्मात् सोऽपि अन्यस्य फलाय कर्तुं प्रभवति तदा अन्यस्य फलम् उद्दिश्य करोति इति कृत्वा अन्यस्य फलम् इत्यपि कर्मणां विधानानुसारेण तादृशं विधानं यदि भवति तर्हि तदिष्यते इत्यपि अवगन्तव्यं काम्यकर्मसु नित्यकर्मसु न शक्यते काम्यकर्मसु इदं सर्वं सम्भवति एवञ्च स च यजेत स्वर्गकामः इत्यादि रूपः कः अधिकारविधिः यजेत स्वर्गकामः इत्येवम् अधिकारविधेः उदाहरणं पूर्वमेव उक्तं कर्मजन्यफलस्य सम्बन्धः अनेन ज्ञायते इति कृत्वा अयम् अधिकारविधिः इति लक्षणस्य समन्वयो भवति अन्यस्य अधिकारित्वम् अपेक्षते इत्युक्तम् अन्यस्य अधिकारः अपेक्षते अवश्यम् अन्यम् उद्दिश्य यदि क्रियते तर्हि अन्यस्य अधिकारः अपेक्षते परन्तु कर्तृत्वम् अपेक्षते इति नास्ति यदा अन्यमुद्दिश्य करोति तदा यः अन्यः सः वर्तते तस्य अनुष्ठाने अधिकारः अपेक्षते इति नास्ति अनुष्ठाने तु अनुष्ठातुरेव योग्यता अपेक्षते न तु फलभोक्तुः सर्वत्र तथा नियमो नास्ति इत्यपि भवति एतत् सर्वं कर्मविषये एव तत्रापि मया उक्तं सर्वत्र न सम्भवति यत्र तादृशं विधानम् उपलभ्यते तत्रैव केषुचित् कर्मसु तत् न सम्भवति इत्यपि अस्ति स्वर्गमुद्दिश्य यागं विदधता अनेन स्वर्गकामस्य यागजन्यफलभोक्तृत्वं प्रतिपाद्यते स्वर्गकामो यजेत इति वाक्येन किं प्रतिपाद्यते स्वर्गमुद्दिश्य यागं विदधता अनेन स्वर्गमुद्दिश्य यागरूपां क्रियां करणत्वेन विदधता अनेन वाक्येन किं प्रतिपाद्यते स्वर्गकामस्य यागजन्यफलभोक्तृत्वं प्रतिपाद्यते यः स्वर्गकामः करोति यजमानः तस्य नूनं यागजन्यं फलं भविष्यति इति प्रतिपाद्यते काम्यविधिस्थले इदम् अनन्तरं नैमित्तिकं कर्म एकं प्रदर्श्यते यस्य आहिताग्नेरग्निर्गृहान् दहेत् सः अग्नये क्षामवते अष्टाकपालं निर्वपेत् इत्यादिना अग्निदाहादौ निमित्ते कर्म विदधता निमित्तवतः कर्मजन्यपापक्षयरूपफलस्वाम्यं प्रतिपाद्यते इति इदमेकं नैमित्तिकं कर्म विधीयते कथं पश्यन्तु यस्य आहिताग्नेः अग्निः गृहान् दहेत् कश्चित् आहिताग्निरस्ति तस्य केनापि कारणेन यागशालायाम् अग्नि कणाः बहिरागताः तदानीं गृहस्य दाहो जातः यद्येवं जायते तदानीं नैमित्तिकी काचन इष्टिः कर्तव्या इति तत्र नैमित्तिकम् एकं विधानमस्ति तदेव इदं प्रदर्श्यते यस्य आहिताग्नेः अग्निः गृहान् दहेत् सः अग्नये क्षामवते अष्टाकपालं निर्वपेत् अग्नये क्षामवते इति
तत्र एतादृशस्थले देवतायाः विशेषणं यदा दृश्यते तदा अस्माभिः तत्र व्याख्यानं तत्र अवयवार्थं स्वीकृत्य किमपि व्याख्यानं न क्रियते तत्र किमपि विशेषणं क्षामवती क्षामवान् अग्निः क्षामवत्त्वविशिष्टः अग्निः इति अग्निः इत्युक्ते अग्निदेवता इयम् अग्निः इत्युक्ते लौकिकः अथवा संस्कृतः आहवनी अग्निः इत्यर्थो न अग्निः इति शब्दः देवतापरतयापि प्रयुज्यते तत्र होमाधिकरणपरतयापि प्रयुज्यते सप्तम्या यदि निर्देशः क्रियते तर्हि होमाधिकरणम् इति ज्ञायते चतुर्थ्यन्तेन यदि निर्देशः क्रियते तर्हि देवता इति ज्ञायते प्रकृते तु अग्नये इति चतुर्थ्यन्तेन निर्देशो भवति तस्मात् इदं देवतावाचकं पदम् इति निश्चीयते तत्र केवलस्य अग्नेः देवतात्वं न किन्तु क्षामवत्त्वविशेषणविशिष्टस्य अग्नेः इति उच्यते कोऽसौ क्षामवत्त्वविशेषणविशिष्टः अग्निः इति नैव प्रष्टव्यम् उत्तरं नैव वक्तुं शक्यते एवं यथाशब्दम् अवगन्तव्यं तावदेव एवं बहुत्र देवतायाः विशेषणानि भवन्ति शिपिविष्टाय विष्णवे इति भवति कात्र देवता अस्मिन् यागे इत्युक्ते केवलविष्णुर्न शिपिविष्टत्वविशिष्टविष्णुः इत्युच्यते तावदेव व्याख्यानं समाप्तं शिपिविष्टत्वविशिष्टो विष्णुः अत्र देवता इति उच्यते तावदेव व्याख्यातुं शक्यते तस्य अग्रे अस्माभिः गन्तुं न शक्यते एवं बहुत्र वर्तते माहेन्द्रः इन्द्रः तत्र इन्द्रदेवता अन्या माहेन्द्रदेवता महत्त्वविशिष्ट इन्द्रः एवं रीत्या भवति बहुत्र विशेषणविशिष्टत्वेन देवतायाः भेदः अङ्गीकृतो वर्तते इत्यवगन्तव्यम् एवञ्च एवं यस्य आहिताग्नेः गृहदाहो जातः तदानीम् अष्टाकपालं नर्ववेद् इत्येकम् इष्टिः विहिता वर्तते इयम् इष्टिः नैमित्तिकेष्टिः अस्याः इष्टेः निमित्तं किम् इत्युक्ते गृहदाहः कस्य गृहदाहः अस्माकं गृहदाहे जाते इयम् इष्टिकर्तव्या इति न आहिताग्निः यः वर्तते तस्य गृहदाहे जाते तेन इयम् इष्टिकर्तव्या इति विधीयते तर्हि अस्मिन् कर्मणि कः अधिकारी भवति इति चेत् प्रथमतः सः आहिताग्निर्भवेत् अनन्तरं तस्य गृहदाहरूपं निमित्तं च भवेत् गृहदाहरूपं निमित्तं यदि नास्ति तर्हि इयम् इष्टिः न कर्तव्या यदि आहिताग्निर्नास्ति तदानीमपि इयम् इष्टिः न कर्तव्या एवञ्च एतादृशस्थले अनया इष्ट्या किं प्रयोजनम् इति चिन्तायां पापक्षयरूपं फलस्वाम्यं प्रतिपाद्यते अत्र किमपि फलस्य निर्देशो नास्ति यत्र फलस्य निर्देशो नास्ति तत्र पापक्षयरूपं फलं कल्प्यते इति वर्तते अकरणे प्रत्यवायोऽपि भवति करणे सति पापस्य क्षयोऽपि भवति उभयं भवति केवलं करणे सति किमपि फलं नास्ति इति न अकरणे यः प्रत्यवायः सः न उत्पद्यते तावन्मात्रं न पापस्य कस्यचित् क्षयश्च भवति इति नित्यनैमित्तिकयोः कर्मणोः अयं स्वभावः इति सर्वत्र निर्णीतमस्ति तत्र काम्यविधिर्वा अथवा नित्यविधिर्वा इति कथं निश्चीयते इति इदानीम् एका शङ्का पृच्छ्यते विश्वजिन्यायेन स्वर्गः कल्प्यते वा न वा इति विश्वजिन्यायेन स्वर्गः सर्वत्र न कल्प्यते विश्वजिन्यायः काम्यस्थले प्रवर्तते नित्यस्थले नित्यनैमित्तिकस्थले विश्वजिन्यायस्य प्रवृत्तिः नाङ्गीक्रियते इदानीम् अन्येषां शङ्का भवेत् कोऽयं विश्वजिन्यायः इति विश्वजिन्यायः इत्युक्ते अयं भवति विश्वजिता यजेत इत्येकः यागो विहितः अयं सोमयागस्य विकृतिभूतः कश्चन यागः तत्र अधिकारविधिरेव नास्ति परन्तु अयं काम्यो यागः इति निश्चितमस्ति परन्तु काम्यस्थले पठितत्वात् काम्यो यागः अयम् इति निश्चितमस्ति परन्तु तत्र फलं किमपि न निर्दिष्टं तर्हि निष्फलोऽयं यागः स्यात् इति चेन्न निष्फलोऽयं यागः इति न यत्र फलं न श्रुतं काम्यस्थले तत्र सर्वत्रापि उत्सर्गतः स्वर्गस्यैव कल्पनम् इति निश्चितमस्ति स स्वर्ग स्यात् सर्वान् प्रत्यविशिष्टत्वात् इत्येकं जैमिनीयं सूत्रं सः स्वर्ग स्यात् स्वर्ग एव तत्र फलत्वेन कल्पनीयः कुतः तत्र कः न्यायः इति चेत् सर्वान् प्रत्यविशिष्टत्वात् स्वर्गरूपम् इदं फलं सर्वेषाम् इच्छाविषयो भवति सर्वेषाम् इच्छाविषयो न भव कस्यापि इच्छाविषयो न भवति इति न एवञ्च सर्वेषाम् इच्छायाः यो विषयः सः यदा फलत्वेन कल्प्यते तर्हि भूयसां तत्र अधिकारित्वं लभ्यते इति कृत्वा
सर्वेषां इच्छा विषयत्वेन उपस्थितः प्रसिद्धः सः स्वर्ग एव फलत्वेन कल्पयितुं योग्यः इति न्यायः। तस्माद् अयमेव विश्वजिन्यायः इति उच्यते। केचन पृच्छेयुः स्वर्गः सर्वेषाम् इच्छा विषयो न, एतावत् विरक्ताः वर्तन्ते, संसारे एव विरक्ताः वर्तन्ते, तेषां स्वर्गस्तु न इच्छा विषयः इति चेत् तदस्तु, विरक्तास्तु कर्मण्य अधिकारिण एव न भवन्ति इत्यवगन्तव्यम्। विरक्तानाम् अत्र आनयनं कः करोति? विरक्तानां वा सन्यासिनां वा तादृशानां कृते इदं वाक्यं नैव प्रवर्तते। एवञ्च ये कामिनः वर्तन्ते तेषां कृते खलु अयम् इदं वाक्यं तानेव विषयीकरोति, तानेव उद्दिश्य प्रवर्तते इति कृत्वा, ते एव इदानीं गृह्यन्ते इति कृत्वा, तेषां सर्वेषाम् अयम् इच्छा विषयो भवितुमर्हति, न भवति इति तु न वक्तुं शक्यते। तस्मात् तत्र इतः कामिनः इत्यस्य कोऽर्थः विषयजन्यं सुखमिच्छन्ति, तावदेव खलु। विषयसम्बन्धेन यद्यत् सुखं सम्पादयितुं शक्यते तत्सर्वं मम भवतु, यथासम्भवं भवतु इति यः इच्छति स एव कामी इत्युच्यते, स एव संसारी इत्युच्यते। स तु संसारनिवृत्तिं न इच्छति, किन्तु संसारः सम्यक् अनुवर्ततां इति इच्छति। तत्र न वारयितुं शक्यते, तेन कोऽपि दोषो नास्ति, तेन कश्चन प्रत्यवायो भवति, पापं भवति इति। संसारः अनुवर्तते तावदेव, तस्य अनुवृत्तिमेव सः इच्छति च। अस्मिन् जन्मनि यथा मया सुखेन जीवनं कृतं, जन्मान्तरेपि तथैव भवतु, दुःखं विना, प्रबलं दुःखं विना। किञ्चित् दुःखं तु भवति इति सः जानात्येव, तद् ज्ञात्वैव सः प्रवर्तते। किञ्चित् दुःखं भवति, भवतु, सह्यते, अधिकं तु सुखमेव यथा स्यात्, तथा मम विषयसम्बन्धो भवतु इति यः इच्छन् तत्र न्याय्यं मार्गं जिज्ञासते तं प्रति वेदः उपदिशति एवं कुरु इति। एवञ्च अधार्मिकस्य कृते न, धार्मिकं न्याय्यं मार्गं यः गवेषयति तस्य कृते उपदिशति तावदेव। तर्हि तादृशानाम् इदम् इच्छाविषयो भवति, तस्मात् सर्वेषाम् अविशेषेण इच्छाविषयत्वात् स्वर्ग एव फलं कल्प्यते इति। अयं लौकिकन्याय एव, लोकेपि पश्यन्तु काचन स्पर्धा क्रियते, स्पर्धा वा किञ्चित् कश्चन कार्यक्रमः, तत्र पुरस्कारो भवति। कः पुरस्कारः देयः इत्युक्ते इदं देयं, तद् देयम्, एतद् देयं, तद् देयम्, एवम् अनेके कल्पाः आगताः। तत्र अन्ततो गत्वा कश्चित् उक्तवान् एतत् सर्वं मास्तु, यदि इदं दीयते इति उच्यते कश्चित् पदार्थः, सः पदार्थः यस्य सविधे भवति तस्य तु तत्र इच्छा न भवति, तस्य तु तत्र कार्यक्रमे किं पार्टिसिपेशन् कर्तव्यम् इति इच्छा न भवति। तर्हि अन्यत् किञ्चित् पदार्थो दीयताम् इत्युक्ते सः पदार्थः यस्य सविधे वर्तते तस्य तत्र आग्रहो न भवति। तस्मात् यत्किञ्चित् पदार्थः येन इष्यते तत्सर्वं क्रेतुं येन पदार्थेन शक्यते, केन शक्यते? धनेन। तस्मात् सहस्रं दीयते, लक्षं दीयते इत्युक्ते समीचीनं, लक्षं दीयते, लक्षं स्वीकृत्य यदभीष्टं तत् क्रेतुं शक्नुमः वयं, तस्मात् कार्यक्रमे गच्छामः, स्पर्धायां प्रविशामः इति भवति किल। तस्मात् सर्वेषाम् अविशेषेण इच्छाविषयः यद्धनं तदेव तत्र पुरस्कारत्वेन कल्पनीयम् इति निश्चयो भवति। अयमेव विश्वजिन्यायः, परन्तु विश्वजिन्यायः नित्यस्थले न प्रवर्तते, तस्मात् विश्वजिन्यायेन स्वर्गः फलं न कल्प्यते, किन्तु पापक्षयरूपं फलं नित्यनैमित्तिकयोः कल्प्यते इत्यवगन्तव्यम्। एवम् अहरः सन्ध्यामुपासीत, अहरः सन्ध्यामुपासीत इत्यादिना शुचिविहितकालजीविनः सन्ध्योपासनजन्यप्रत्यवायपरिहाररूपं रूपफलस्वाम्यं बोध्यते इति। अहरः सन्ध्यामुपासीत, अहरः प्रत्यहं सन्ध्या उपासनं, सन्ध्यावन्दनं कर्तव्यम् इति विधानमस्ति। इदं विधानं कस्य भवति? विहितकाल शुचिविहितकालजीविनः, शुचिर्भूत्वा विहितकाले यः जीवति, त्रयमपेक्षते, शुचित्वं, शुचित्वं नाम आशौचादिरहितत्वम् एकम्, अनन्तरं स्नानादिना सम्पाद्यं शुचित्वम् अपरम्। एतद्वयं तत्र शुचिशब्देन विवक्षितम्। अनन्तरं विहितकालः सः भवेत् यस्मिन् कस्मिंश्चित् काले इति न, विहिते काले, विहितकालोऽप्यपरं निमित्तम्। अनन्तरं जीवी भवेत् सः, श्वासोच्छ्वासवान् भवेत्। एवं एतत् त्रयं यदि विद्यते
तर्हि तेन सन्ध्योपासनं कर्तव्यम् इति विधानमस्ति। एवञ्च सन्ध्योपासनस्य किं निमित्तम् इत्युक्ते शुचित्वं विहितकाले जीवित्वं, विहितकालः जीवनम्, एतत्त्रयं निमित्तं भवति। एतत्त्रयं मिलित्वा निमित्तम्, एतत्त्रिषु अन्यतमं यदि नास्ति तर्हि तत् नैमित्तिकं कर्म नैव कर्तव्यं भवति। सन्ध्योपासनं विधीयते। तस्य सन्ध्योपासनस्य किं भवति? सन्ध्योपासनजन्यप्रत्यवायपरिहाररूपफलस्वाम्यं बोध्यते। प्रत्यवायपरिहारो भवति, अनन्तरं तत्र पापक्षयरूपं फलञ्च भवति इति पूर्वोक्तरीत्या स्वीकर्तव्यम्। अहरः सन्ध्यामुपासीता इत्यादिना तद्बोध्यते इत्युक्तं। कुत्र बोधकशब्दो नास्ति किल इति शङ्का भवति। अहरः सन्ध्यामुपासीता इत्येव उक्तं, बोधकशब्दो नास्ति, अनेन पापक्षयो भवति इति नोक्तं तत्र। इत्युक्ते तथा न, धर्मेण पापमपनुदति इति सामान्यवाक्यमेकमस्ति। इदं वाक्यं सर्वत्र सम्बध्यते। नित्यनैमित्तिकेषु कर्मसु सर्वत्र अस्य वाक्यस्य सम्बन्धो भवति इति कृत्वा, इदं च सामान्यवाक्यम् अनारभ्याधीतवाक्यम् इति कृत्वा, सर्वत्र इदं वाक्यम् अपेक्षायां सत्यं, यत्र फलं न श्रुतं तत्र इदं वाक्यं कार्यं करिष्यति। विश्वजिन्यायः काम्यस्थले अन्यत्र इदं वाक्यं कार्यं करिष्यति। एवञ्च अहरः सन्ध्यामुपासीता इत्यत्र फलस्य अश्रवणादेव, यदि फलस्य, पश्यन्तु, फलस्य श्रवणं नास्ति, फलमेव मास्तु इति वक्तुं शक्यते वा? न शक्यते। यतोहि कोऽपि न प्रवर्तते। फलं यदि न भवति, निष्फले कर्मणि न कोऽपि प्रवर्तते, तस्मात् फलान्वयः अवश्यं वक्तव्यः इति तु निश्चयः। तस्मात् फलं वक्तव्यं। कोऽपि न प्रवर्ततां इत्युक्ते विधिवैयर्थ्यम्, अयमेव दोषः अस्माकम् अन्ततो गत्वा न केनचित् वाक्येन अनर्थकेन भवितव्यम् इत्येतदर्थं खलु वयं मीमांसाम् आरब्धवन्तः। तस्मात् फलम् अवश्यं कल्पनीयम् इति। एवञ्च सन्ध्योपासनजन्यप्रत्यवायपरिहाररूपं फलस्वाम्यं बोध्यते, तच्च फलस्वाम्यं तस्यैव यः अधिकारविशिष्टः। फलभोक्तृत्वं कस्य भवति? तस्यैव भवति यः अधिकारविशिष्टः करोति, अधिकारं सम्पाद्य करोति, अन्यस्य तु न भवति, केवलं कालक्षयमात्रम् इति ज्ञातव्यम्। एवञ्च तच्च फलस्वाम्यं तस्यैव यः अधिकारविशिष्टः। अधिकारस्तर्हि कस्य इत्युक्ते अधिकारश्च स एव यद् विधिवाक्येषु पुरुषविशेषणतया श्रूयते। कश्चन शङ्काविशेषः उत्थाप्यते, विरक्तानां कर्मसु अधिकारो नास्ति चेत् कर्म विना ज्ञानं कथम् उत्पद्यते इति शङ्का क्रियते। तत् समीचीनम्, यतः ज्ञानोत्पत्त्यर्थं यत् कर्म तदनुष्ठेयमेव। विरक्तस्य कर्मस्वधिकारो नास्ति इत्युक्ते एतादृशेषु कर्मस्वधिकारो नास्ति इत्यभिप्रायः, अत्यन्तं विरक्तस्य इति। अन्यस्यापि ईश्वरार्पणबुद्ध्या कर्म कुर्वतः भवति, एवं रीत्या स्वर्गादिषु इच्छा न भवेत्। सन्यासं स्वीकर्तुं यावती योग्यता अपेक्षते तावती योग्यता यद्यपि नास्ति, तथापि ईश्वरार्पणबुद्ध्या कर्मानुष्ठानं तु सम्भवति। भगवता गीताकारेण उक्तदिशा ईश्वरार्पणबुद्ध्या कर्तव्यम्, इदं सर्वेणापि कर्तुं शक्यते, तादृशस्यापि मास्तु, चिन्ता नास्ति। अत एव मया उक्तं, काम्यं कर्म न कृतम् इत्यस्य को तेन कोऽपि दोषो वर्तते वा? नास्ति एव। ये ये कामनया कर्म कर्तुमिच्छन्ति किञ्चित् फलविशेषं विषयसम्बन्धिसुखं प्राप्तुम् अदृष्टद्वारा फलजनकेषु कर्मसु प्रवर्तन्ते, तान् सर्वान् उद्दिश्य अयं विश्वजिन्याय प्रवर्तते इति मया उक्तम्। ये अन्ये भवन्ति, ते सन्यासं प्रविष्टवन्तो वा ततः पूर्वदशायां विद्यमानो वा, ये केऽपि वा भवन्तु, जीवन्मुक्ताश्च वा भवन्तु, तेषां तान् प्रति इदं न प्रवर्तते, तस्मात् दोषो नास्ति। कामिनः ये भवन्ति तान् प्रत्येव प्रवर्तते इति तु स्थितमेव। इदानीं पङ्क्तिं पठामि, तच्च फलस्वाम्यं तस्यैव यः अधिकारविशिष्टः, अधिकारश्च स एव यद् विधिवाक्येषु पुरुषविशेषणत्वेन श्रूयते। विधिवाक्येषु पुरुषस्य किमपि, कर्तुः किमपि विशेषणं श्रुतं चेत् तत् सर्वम् अधिकारकारणम् इति ज्ञातव्यम्। यथा पूर्वं पश्यन्तु, यस्य आहिताग्नेरग्निर्गृहान् दहेत् इत्यस्ति किल, तर्हि आहिताग्नित्वं
गृहदाहवत्वम् इत्येतद्वयं तस्य विशेषणम्। एतद् विशेषणद्वयं तत्र अधिकारकारणम्। एतद् विशेषणद्वयं विना सा इष्टिः तेन न कर्तव्या भवति। तदेव उक्तम् अधिकारश्च स एव यत् विधिवाक्येषु पुरुषविशेषणत्वेन श्रूयते, यथा काम्येकर्मणि फलकामना। काम्येकर्मणि काम्यकर्मानुष्ठाने प्रथमा योग्यता भवति फलकामना। फलकामनां विना पूर्वतः तत् काम्यं कर्म फलं न ददाति, तदपि अवगन्तव्यम्। काम्यं कर्म फलकामनां विना कुर्वतः कृते फलं न ददाति। मध्ये कामना नष्टा चेत् तत् नैमित्तिकं कर्म भविष्यति। गीताभाष्ये आरम्भे उक्तं, गीताभाष्ये आरम्भे ये जानन्ति ते जानन्तु, तत्र भाष्यकारैः उक्तं सामि कृते विनष्टे विनष्टायां फलकामनायां तदेव कर्म। इदानीं काम्यं न भवति, पुनः कामना मध्ये गता, कामनया एव कर्म आरब्धवान्, तर्हि मध्ये तस्य कामना गता, इदानीं प्रयोजनं नास्ति इति कृत्वा तत् तावदेव त्यक्त्वा गम्यते वा, न शक्यते इति मीमांसायां षष्ठाध्याये निरूपितं। तदेव स्मृत्वा भाष्यकारः तत्र लिखति भगवत्पादाचार्यः, मीमांसायां षष्ठाध्याये निरूपितं। किं निरूपितम् इत्युक्ते इयं शङ्का उत्थापिता, कामनापूर्वकं कश्चन कर्म आरब्धवान्, कर्म मध्ये तस्य कामना विनष्टा, इदानीं कर्म तत्रैव त्यक्त्वा सः गन्तुमर्हति वा, अवशिष्टं समापनीयं न वा इति। अवश्यं समापनीयमेव इति निर्णयः कृतः। तत् कथं कामनां विना किमर्थं करोति सः इत्युक्ते आरब्धं खलु तेन, आरब्धस्य परिसमाप्तिरपेक्षते, आरम्भ एव तत्र परिसमाप्तौ निमित्तं भवति। एवञ्च कामनायां नष्टायां ततः परं तत् काम्यकर्म यद्यपि न भवति तथापि नैमित्तिकं तु भवत्येव, तस्मात् नैमित्तिकत्वात् अकरणे प्रत्यवायो भवति, मध्ये परित्यागे सति प्रत्यवायो भवति। तद्भवति इत्यत्र अनेकानि प्रमाणानि प्रदर्शितानि। यदि मध्ये परित्यागः क्रियते तर्हि प्रायश्चित्तं विहितमस्ति, शिष्टनिन्दा भवति, शिष्टनिन्दया शिष्टनिन्दादिना प्रायश्चित्तविधानादिना च तत्र प्रत्यवायविशेषः अनुमीयते। तस्मात् कर्म आरब्धं चेत् आरम्भ एव इदानीं निमित्तं भवति, तस्मात् आरम्भरूपं निमित्तं पुरस्कृत्य तस्य नैमित्तिकत्वं तु अस्ति एव। मध्ये कामनायां विनष्टायां सत्यामपि कर्म परिसमापनीयमेव इति षष्ठाध्याये निरूपितम्। अनेके विषयाः एवम् अस्माभिः वक्तुं शक्यन्ते, कालो नास्ति इति कृत्वा मया मनसि आगताः अपि अनेके विषयाः नोक्ताः, यदि समयो भवति तर्हि अन्ते निरूपयिष्यामः। बहवः विषयाः न्याय्येन मार्गेण निर्णीताः वर्तन्ते। अस्माकं सामान्यधर्मानुष्ठानाम् अर्थं ये प्रवर्तन्ते तैरपि अवश्यं ज्ञातव्याः अनेके विषयाः षष्ठाध्याये विशेषेण निरूपिताः सन्ति। मीमांसायां षष्ठाध्याये एव अधिकाराध्यायः, अधिकाराध्याये धर्मशास्त्रीयाः अनेके अंशाः निरूपितास्सन्ति। तत्सर्वं ज्ञायते चेदेव अस्माकं धार्मिकं यत् यद्यत् कार्यम् अस्माभिः क्रियते तस्य मूलम् अवगन्तुं शक्यते। किं पृष्टं, कस्यचित् स्वर्गे लब्धे ततः परम् अनुष्ठेयं कर्म अस्ति वा इति एकं चोद्यम् उत्थाप्यते। स्वर्गे लब्धे, स्वर्गं गतेन तत्र गत्वा किमपि कर्म अनुष्ठेयं नास्ति, तत्र कर्मानुष्ठाने अधिकारो नास्ति, न देवानां देवतान्तराभावात् इति जैमिनीयं सूत्रं विद्यते। देवानां कर्मसु अधिकारो नास्ति इति सूत्रकारेणैव उक्तं, तच्च निर्णीतं वर्तते। एवञ्च देवताभावं प्राप्य तत्र भोगभूमिः, इयमेका कर्मभूमिः, अन्यत् सर्वं भोगभूमयः इत्युक्तं, तर्हि भोगे एव अधिकारः, तेन दोषो नास्ति, अकरणे प्रत्यवायो वा किमपि नास्ति। एवञ्च कर्मवैयग्र्यं नास्ति इत्येव तस्मिन् लोके सुखम् इत्युच्यते, कर्मवैयग्र्यं नास्ति, भोगमात्रम् इति वर्तते। परन्तु किं भवति, क्षीणे पुण्ये मर्त्यलोकं विशन्ति इति वर्तते इति कृत्वा, इदं च पुण्यं क्षैष्णु वर्तते न तु नित्यं, जन्यत्वादेव क्षैष्णु वर्तते। तद्यथा इह कर्मचितो लोकः क्षीयते एवमेव अमुत्र पुण्यचितो लोकः क्षीयते इति। दक्षयागादिपुराणकथा कथम् इति पृच्छति। दक्षयागादिपुराणकथायां यद्यद् वर्णितं तत्सर्वं
तथैव स्वीकर्तुं न शक्यते पुराणस्य अर्थवाद प्रायत्वाद् तत्र सूचकमात्रम् इति मन्तव्यम्। अन्यथा एतादृश कर्मनियमानां तत्र क्वापि वैदिकी व्यवस्था तथा न दृश्यते। तत्र कथं भवति दक्षयागादि पुराणकथायां ये ये हविर्भोक्तारो देवाः ते स्वयमेव तत्र समागताः इति वर्तते। तदपि आलोचयितुम् अशक्यमेव। एवञ्च पुराणकथायां बहु भवति मध्ये मध्ये स्वर्गं गत्वा आगच्छन्ति राजानः तत्सर्वं यथावदस्माभिः उपपादयितुं न शक्यते न च उपपादनीयमपि। एवमेव तथैव उपपादनीयम् इत्यत्र कापि राजाज्ञा नास्ति। पुराणानां शैली तथा वर्तते। धर्मबोधने एव तत्र तात्पर्यम् इति तु साम्प्रदायिक एव पन्थाः न तु असाम्प्रदायिकपन्थाः। साम्प्रदायिकानामपि अयमेव निर्णयो वर्तते पुराणादिविषये। स्वर्गनरकादिवर्णने वर्णनेपि तथैव यादृशं वर्णनं तत्र उपलभ्यते तथैव तत्र अनुभवो तथैव सामग्री तत्र भवति इत्यभिप्रायो नास्ति। परन्तु विलक्षणं सुखं तु भवति विलक्षणं दुःखं तु भवति तत्र सन्देहो नास्ति। तादृशम् उत्कृष्टं दुःखम् उत्कृष्टं वा सुखम् अनेन पार्थिवेन शरीरेण भोक्तुम् अशक्यं। तस्मात् तादृशं लोकान्तरं सम्भाव्यते तच्च अवश्यं सम्भावनीयं। तस्य तत्स्थलं कुत्र इत्यादिकं न प्रष्टव्यम् अस्माभिः निश्चित्य न वक्तुं शक्यते। परन्तु तादृश अनुभवः यथा प्राप्तुं शक्यते तादृशाः भूमिकाविशेषाः अस्मिन् ब्रह्माण्डे क्वापि भवितुमर्हन्ति इति तु सम्भावयितुं शक्यं। यतोहि अनेन शरीरेण सर्वांशेन नाम अनेन शरीरेण भोक्तुम् अनुभवितुं शक्यस्य सुखस्यापि परिमितिरस्ति दुःखस्यापि परिमितिरस्ति। दुःखं कियत् दुःखं भोक्तुं शक्यते अनेन शरीरेण कियान् दण्डः दातुं शक्यते अस्मिन् शरीरे स्थितवतः नैव शक्यते। यदि एकं परिमाणम् अतिरिच्य दण्डो दीयते तर्हि सः मोहं गच्छति। मोहं गतस्य तस्य पुनः दुःखानुभवो नास्ति अथवा उन्मत्तो भविष्यति ततः परं दुःखानुभवो नास्ति अथवा प्राणान् त्यजति ततः परं दुःखानुभवो नास्ति अथवा रीत्यन्तरम् आलोच्य सः मनः परिष्करोति शान्तो भविष्यति ततः परमपि तस्य दुःखानुभवो नास्ति। अवगन्तव्यं तस्मात् अनेन पार्थिवशरीरेण अनुभवितुं शक्यस्य सुखस्य दुःखस्य च सीमा वर्तते। अस्तु तावदेव असुखं तावदेव दुःखञ्च अस्मिन् ब्रह्माण्डे इति न कल्पयितुं शक्यं। यतोहि तर्हि इयं प्रपञ्चरचना न्याय्या न स्यात्। अस्याः प्रपञ्चरचनायाः न्याय्यत्वम् अपेक्षते इति सर्वेषां सम्मतं। तत् कथं सम्पादयितुं शक्यते पश्यन्तु। पञ्चजनान् कश्चित् मारितवान् अन्यस्तु पञ्चशतं जनान् मारितवान्। इदानीं पञ्चजनान् यः मारयति तस्य कृते यो दण्डः दीयते दण्डो दातुं शक्यते तस्य कियत् गुणः अधिकः दण्डः पञ्चशतं जनान् मारितवतः देयः आलोचयन्तु। समानो दण्डः इति युज्यते वा? दण्डस्य यथा दोषं दण्डे वैचित्र्यम् अपेक्षते न वा? वयम् इच्छामो न वा? तर्हि अस्मिन् लोके अनेन पार्थिवशरीरेण पार्थिवशरीरं स्वीकृत्य स्थितवतः उपरि अस्माभिः कियान् दण्डः दातुं शक्यते तत्र परिमितिरस्ति। अन्ततो गत्वा यथा तस्य मरणपर्यन्तं दण्डः मरणपर्यन्तं दण्डो नाम कः भवति? कण्ठे बद्ध्वा परिसमाप्यते तावदेव। तेन कियद् दुःखं तस्य भवति? किमपि न भवति। परन्तु तेन या चेष्टा कृता तेन या पीडा लोके अनुष्ठिता तस्य उचितं फलं तेन लब्धं वा इत्यालोचनीयं। लब्धम् इति मन्यतां पञ्चजनानां यज्जनान् यः मारयति तस्य यद्दुःखं यो दण्डः तदपेक्षया को दण्डः युष्माभिः दीयते पञ्चशतं जनान् यः मारितवान् तस्मात् नूनं पञ्चशतजनहन्तुः पुरुषस्य तादृशो दण्डः कश्चन देवो वर्तते तादृशं दुःखं तेन भोक्तव्यं भोक्तव्यं चेत् तादृशो भूमिकाविशेषः अस्मिन् ब्रह्माण्डे क्वचित् अपेक्षते। सः अस्माकं किं भवति धर्मपक्षपादिनां सर्वेषां तत् बुद्धौ वर्तते तदन्यथा अयं लोकः इयं लोकरचना युक्ता न भवति। तस्मात् तादृशव्यवस्था काचन अस्मिन् भूमण्डले
प्रपञ्चरचयित्रा प्रकल्पितैव सम्भाव्यते इति अस्माभिः आलोचयितुं शक्यते। मया नाममात्रम् उक्तम्, अस्मिन् विषये बहुविधं युक्तियोजनम् अस्माभिः सम्भावयितुं शक्यते। दार्शनिक मार्गे स्थितवद्भिरस्माभिः एतादृश भूमिकाविशेषाणां कल्पने किं कारणम् इत्येतत् बहुधा सम्भावयितुं शक्यं। दिग्दर्शनमात्रं मया कृतम्, अधिकं वक्तुम् अवकाशो नास्ति, पङ्क्तियोजनं कर्तव्यमित्यहम् अग्रे गच्छामि। इदानीं नित्य काम्यकर्मणां विषये उच्यमानमासीत्। नित्यनैमित्तिकानां कर्मणामपि एवम् अदृष्टद्वारा यदा फलं भवति तदा यद्यपि काम्यं फलं विषयसुखरूपं फलं कल्पयितुं न शक्यं तथापि पापक्षयरूपं फलं कल्प्यते एव। काम्ये कर्मणि फलकामना, नैमित्तिके कर्मणि निमित्तनिश्चयः। नैमित्तिके कर्मणि कः अधिकारी भवति? यथा काम्ये कर्मणि फलकामनावान् अधिकारी भवति तथा नैमित्तिके कर्मणि निमित्तनिश्चयवान् अधिकारी भवति। यस्य तु निमित्तविषयकः निश्चयः वर्तते स एव तत्र अधिकारी। अतः सम्यक् अवगन्तव्यं, निमित्तम् अस्ति इत्येतावता सः अधिकारी न भवति, किन्तु निमित्तं जानाति चेत् अधिकारी भवति। निमित्तम् अस्ति इत्येतावता अधिकारी न भवति, किन्तु निमित्तं जानाति चेदेव अधिकारी भवति। किमर्थमुच्यते? अस्माकम् आशौचानुष्ठानं भवति, बन्धुमरणे सति आशौचमनुष्ठीयते, जनने सत्यपि आशौचमनुष्ठीयते। अत्र आशौचानुष्ठाने कथं? यस्मिन् दिने अस्माभिः मरणं श्रुतं, मरणरूपं निमित्तम् अस्ति इति यदा ज्ञायते ततः प्रभृत्येव आशौचानुष्ठानं, न तु ततः पूर्वं। मरणरूपं निमित्तं ततः पूर्वमेव जातं, परह्यः मृतः, मृत इति तु अद्य ज्ञातं, तर्हि अद्य प्रभृति आशौचानुष्ठानं भवति। तत् कुतः इत्युक्ते निमित्तनिश्चयः अधिकारिविशेषणं, न तु निमित्तवत्त्वमात्रं। तर्हि निमित्तनिश्चयवान् अधिकारी इत्युच्यते। नित्ये सन्ध्योपासनादौ शुचिविहितकालजीवित्वं, शुचित्वं विहितकालजीवित्वञ्च, विहितकाले जीवनम् अस्ति, अहं जीवी अस्मि, अहं शुचिरस्मि, अयं विहितकालो वर्तते इत्येतत्त्रयं यो जानाति तस्यैव तत्र अधिकारः। नित्यं नैमित्तिकम् इति शब्दद्वयं प्रयुज्यते, अनयोः को भेदः इति बहूनां शङ्का भवति। यतोहि नित्यं नित्यकर्म इति यदुच्यते तत्रापि निमित्तमस्ति, नैमित्तिककर्म इति यदुच्यते तत्रापि निमित्तसम्बन्धो वर्तते। यथा उक्तं खलु, आहिताग्निरग्निर्गृहान् दहेत्, इदं नैमित्तिकं कर्म, तत्र निमित्तं किञ्चिदुच्यते। जातेष्टिः नैमित्तिकं कर्म, तत्र पुत्रजननं निमित्तमित्युच्यते। सन्ध्यावन्दनादिकं नित्यकर्म, तत्रापि विहितकालशुचिजीवित्वं निमित्तं भवति इत्युच्यते। तर्हि नित्यकर्मणः नैमित्तिककर्मणश्च निमित्तवत्त्वं तुल्यं, निमित्ते सत्येव इदं द्वयमपि अनुष्ठीयते, अवश्यकर्तव्यत्वञ्च तुल्यम्, अकरणे प्रत्यवायश्च उभयत्रापि भवति। तत्र अवश्यकर्तव्यम् इत्यस्यैव अयमर्थः, अकरणे प्रत्यवायो भवति इति, अन्यथा अवश्यकर्तव्यत्वं न स्यात्। तस्मात् अकरणे प्रत्यवायो भवति इत्यपि तुल्यं, तर्हि नित्यं नैमित्तिकम् इति कुतः पृथगुच्यते इति शङ्कायाम् एवं वक्तव्यम्। नियतनिमित्तकं नित्यम्, अनियतनिमित्तकं नैमित्तिकम् इत्यनयोः भेदः ज्ञातव्यः। पुनः वदामि, नियतनिमित्तकं नित्यम्, अनियतनिमित्तकं नैमित्तिकम् इति अयमभिप्रायः। यत् निमित्तं पुरस्कृत्य कर्म अनुष्ठीयते तत् निमित्तं नियतं यदि भवति तर्हि नित्यकर्म इत्युच्यते, नियतं यदि न भवति तर्हि नैमित्तिककर्म इत्युच्यते। किमिदं नियतत्वम् अनियतत्वं च इत्युक्ते, निमित्तं पूर्वमेव निश्चेतं यदि शक्यते तर्हि नियतं निमित्तम् इति ब्रूमः। निमित्तं यदि आकस्मिकं भवति तदा अनियतम् इति ब्रूमः। एवञ्च किं जातं? यस्य कर्मणः निमित्तं यादृच्छिकमस्ति, पूर्वनिर्णय अयोग्यं भवति, तादृशं निमित्तं पुरस्कृत्य यत् कर्म क्रियते तत् नैमित्तिकं कर्म। यस्य कर्मणः निमित्तं पूर्वमेव निश्चेतुं शक्यते तत् नियतं निमित्तम् इत्युच्यते, तादृशं निमित्तं पुरस्कृत्य यत् कर्म क्रियते तत् नित्यकर्म इति व्यवहारः।
नित्यकर्मा इत्यस्य अभिप्रायकः अवश्यकर्तव्यं कर्म इत्यर्थः। इदानीं संध्यावंदनं नित्यकर्म इत्युच्यते। संध्यावंदनं कदा कर्तव्यं श्वः इति तु अद्यैव निश्चेतुं शक्यते। श्राद्धं नित्यकर्म इत्युच्यते। श्राद्धं कदा भविष्यति, कस्मिन् दिने पितुः श्राद्धमस्ति इति पूर्वमेव निश्चेतुं शक्यते। तस्मात् तद् नित्यकर्म इत्युच्यते। ग्रहणं भवति, ग्रहणं नित्यकर्म, यतो हि पूर्वमेव ग्रहणदिनं निश्चेतुं शक्यते। ग्रहणं नित्यं, नित्यकर्म इति अवगन्तव्यं, यतः यादृच्छिकं नास्ति तस्य निमित्तं। पूर्वमेव निश्चेतुं शक्यते अस्मिन् दिने ग्रहणं भवति इति। लोके तु यथा कथञ्चित् व्यवहारो भवेत्, परन्तु शास्त्रज्ञैः एवं निर्णयः कृतः वर्तते। पितृमरणे मरणकाले ये संस्कारः अनुष्ठीयन्ते, और्ध्वदैहिकसंस्काराः, ते सर्वे कीदृशाः भवन्ति? ते नैमित्तिकाः भवन्ति। कुतः? मरणं कदा भवति इति पूर्वमेव निश्चेतुं न शक्यते। जातेष्टिः नैमित्तिका, नैमित्तिकं कर्म इत्युच्यते। कुतः? पुत्रजननं, पुत्रीजननं वा कदा भवति इति निश्चेतुं न शक्यते। गृहदाहेष्टिः इत्युच्यते खलु, इदानीम् आहिताग्नेर्गृहान् दहेत् तदा इदं कर्तव्यम् इत्युक्तम्। इदं नैमित्तिकं कर्म भवति। कुतः? गृहदाः कदा भवति इति केनचित् निश्चेतुं शक्यते वा? एवञ्च यस्य कर्मणः निमित्तं पूर्वमेव निश्चेतुं न शक्यते, तद् अनियतनिमित्तकं नैमित्तिकं। यद् निश्चेतुं शक्यते तद् नियतनिमित्तकं नित्यम् इति नित्यनैमित्तिकयोः भेदः। तत्र अवश्यकर्तव्यं कर्म अकरणे प्रत्यवायो भवति इति कथं ज्ञायते इत्युक्ते, यत्र फलनिर्देशो नास्ति, यत्र फलनिर्देशो भवति तदवश्यं काम्यकर्म इति निश्चेतुं शक्यते। काम्यकर्मविधिर्वा नित्यकर्मविधिर्वा इति कथं निश्चेतव्यम् इत्युक्ते, यस्य कर्मणः विधिवाक्ये अथवा विधिवाक्यसम्बन्धितया वा फलं श्रूयते। इतोपि सरलतया वदामि चेत्, अधिकारविधिः पृथक् अस्ति चेत्, अधिकारविधिः अस्ति चेत् तदवश्यं काम्यकर्म भवति। नित्यनैमित्तिकयोः विषये अधिकारविधिः वेदं न वदति। वेदः स्वयम् अधिकारविधिं न श्रावयति, इत्युक्ते फलं नैव निर्दिशति। फलं निर्दिशति चेत् फलकामनावता कर्तव्यम् इत्येवर्थः। अत एव नित्यविधिवाक्येषु अहरः सन्ध्यामुपासीत इत्युक्तं, राहूपरागे स्नायात् इत्युक्तं। किमर्थम् इति नोच्यते, किमर्थम् इति कुत्रापि नोच्यते। पश्यन्तु, आहिताग्नेरग्निर्गृहान् दहेत् सोग्नये क्षामवते अष्टाकपालं निर्वपेत्, किमर्थम् इत्युक्तं वा? नोक्तम्। एवञ्च इदम् अवगच्छन्तु, फलं यदि साक्षात् निर्दिष्टं तर्हि अवश्यं सः काम्यविधिः, काम्यकर्मविधिः इति निश्चेतुं शक्यते। फलं यदि न निर्दिष्टं तर्हि नित्यविधिर्वा भवति, नैमित्तिकविधिर्वा भवति इति ज्ञातव्यम्। एवञ्च अधिकारः कथं ज्ञातव्यः इत्युक्ते, कर्तृविशेषणत्वेन यत् वर्तते तद्दृष्ट्वा अधिकारो ज्ञातव्यः। अत एव राजा राजसूयेन स्वराज्यकामो यजेत इत्यनेन विधिवाक्येन स्वाराज्यमुद्दिश्य विदधता अपि न स्वराज्यकाममात्रस्य तत्फलभोक्तृत्वं प्रतिपाद्यते, किन्तु राज्ञः सतः स्वराज्यकामस्यैव। अवगतं खलु? राजा स्वराज्यकामः राजसूयेन यजेत इत्युक्तम्। अहमपि स्वराज्यकामः अस्ति। स्वराज्यकामः इत्यस्य कोऽर्थः? स्वराज्यं, स्वयं राजते इति स्वराट्, स्वराजः भावः स्वराज्यम्। तत् स्वराज्यशब्दः क्वचित् मोक्षपरतयापि वेदान्तग्रन्थेषु प्रयुज्यते। स्वराज्यसिद्धिः इति कश्चन ग्रन्थः एव अस्ति। स्वराज्यम् इति मोक्षपरतयापि प्रयुज्यते। काचन शङ्खप्रत्यवाय प्रत्यवायाभावः नित्यनैमित्तिकयोः फलं वा इति पृष्टं। प्रत्यवायाभावः भवति, प्रत्यवायाभावः फलम् इति नोच्यते। नित्यनैमित्तिकयोः अनुष्ठाने सति प्रत्यवायाभावो भवति इत्यस्य कोऽर्थः? नित्यनैमित्तिकयोः करणे अकरणेन यः प्रत्यवायः सम्भावितः आसीत् सः न उत्पद्यते तावदेव। अतः प्रत्यवायपरिहारो नाम फलं न, यतः प्रत्यवायपरिहारः अनेन कर्मणा उत्पद्यते इति नास्ति। सम्यक् ज्ञातव्यम्, अनेन कर्मानुष्ठानेन प्रत्यवायस्य परिहारः उत्पद्यते इति न। यः उत्पत्स्यमानः, उत्पद्यमानत्वेन सम्भावितः यः प्रत्यवायः सः न उत्पद्यते तावदेव। एवञ्च प्रत्यवायस्य अनुत्पत्तिः परिपाल्यते। प्रत्यवायस्य
अनुत्पत्तिः परिपाल्यते। तत्र पश्यतु कन्दुकक्रीडायां सर्वत्र लौकिक उदाहरणं वक्तव्यं खलु। कन्दुकक्रीडायां तत्र किं भवति कॉर्नर मध्ये यः तिष्ठति सः यत्र कुत्रापि कन्दुकं ताडयति। तत् किमर्थं तथा कन्दुकताडनेन परस्य स्थले परस्य गोल पोस्ट मध्ये गोल भवति वा इत्युक्ते न भवति इति न, परन्तु स्वस्य कृते गोल न भवति यथा तस्य प्रागभावः परिपाल्यते। तदर्थं दूरे अन्यत्र ताडयति। एवञ्च अन्यत्र ताडनेन जयं न विवक्षितं पराजयो मा भूदिति। तदर्थं अन्यत्र ताडयिष्यति सः। तद्वत् प्रत्यवायो नोत्पत्तव्यः इत्येतदर्थम् इति अयमेव प्रत्यवायपरिहारो नाम। एवञ्च प्रत्यवायपरिहार इति तु कश्चन कर्मजन्यः पदार्थो न। फलं फलम् इति किमुच्यते वस्तुगत्या मुख्यं फलत्वं जन्यस्यैव फलत्वं। यत् जन्यं भवति तदेव फलम् इति शब्देन वस्तुगत्या वक्तुं योग्यं। प्रत्यवायपरिहारस्तु न कर्मजन्यः, तस्मात् प्रत्यवायपरिहारो न फलम्। तस्मात् फलं किम् इति पृष्टे पापक्षयः इति वक्तव्यं। तत्र पापक्षयो नाम अन्यपापक्षयः। पूर्वम् अस्माभिः सञ्चितानि अनेकानि पापानि भवन्ति खलु, अनेकेषु जन्मसु कृतानि सम्पादितानि पापानि भवन्ति, तेषां मध्ये किमपि किञ्चित् पापं क्षीयते इत्यभिप्रायः। तद् यथा योग्यं, कर्मणः योग्यतानुसारेण तावत् पापं क्षीयते। सर्वं पापं क्षीयते इति न, सर्वं पापं क्षीयते चेत् ततः परं संसारे एव न भवति। तस्मात् यथा योग्यं कर्मणः योग्यतानुसारेण पापं क्षीयते इति व्यवहारः। स्वर्गः कल्प्यते इत्यत्रापि तथैव। स्वर्गः स्वर्गः इति शब्देन उच्यमानः एकरूपः पदार्थो न। स्वर्गः इत्यत्रापि उच्चावचभावो वर्तते, तत्रापि अनेकविधाः भूमिकाविशेषाः भवन्ति। तत्सर्वम् अनेकविधाः लोकाः कीर्त्यन्ते, तत्र भूमिकाविशेषः। तत्रापि सुखतारतम्यं भवति, यतः कर्मतारतम्यानुसारेण सुखतारतम्यं गम्यते इति शाङ्करभाष्यं। कर्मणां तारतम्यं चेत् सुखतारतम्यम् अवश्यं, फलस्य फले तारतम्यं भवति। कर्मजन्यं यद्यत् फलं तत्सर्वं तारतम्ययुक्तम् इत्येतत् प्रतिपादयितुं भाष्यकारः लिखति वेदान्ते। पुण्यकर्म वा भवतु पापकर्म वा भवतु तेन जायमानं फलं तारतम्ययुक्तं वर्तते। तत् कथं? तदनुसारेण कल्पनीयं। यतः गङ्गास्नानं कृतं चेदपि स्वर्गो भवति इत्युच्यते, ज्योतिष्ठोमयागः कृतश्चेदपि स्वर्गो भवति इत्युच्यते चेत् को वा ज्योतिष्ठोमयागं करिष्यति? गङ्गास्नानमेव अलम् अयन् अनायासेन कर्तुं शक्यते इति चेत् न। तत्र जायमानस्य स्वर्गस्यापि उच्चावचभावः कल्पनीयः, वैलक्षण्यं कल्पनीयम्, अवश्यम् अङ्गीक्रियते। यतः कर्मणः स्वभावः अयम्, उत्पद्यमाने फले वैजात्यं भवति। एवमेव पापक्षयेपि वैजात्यं भवति। सन्ध्यावन्दनम् इति स्वल्पं कर्म, तेन जायमानः पापक्षयः स्वल्पो भवति। तदपेक्षया महता आयासेन कर्तव्यानि कर्माणि, नित्यनैमित्तिकानि कर्माणि भवन्ति, तेषाम् अनुष्ठानेनापि तदपेक्षया अधिकः पापक्षयो भवति, अधिकानां पापानां क्षयो भवति इत्येवं सर्वत्र कर्मसु अभ्युदयं भवति। एवञ्च राजा स्वाराज्यकामः, अत्रैव आगच्छामः पुनः। राजा स्वाराज्यकामः इत्युक्तं तत्र स्वाराज्यम् इति शब्देन किं विवक्षितम् इति स्पष्टं नास्ति, परन्तु राजा इत्यनेन किं विवक्षितम् इति स्पष्टं भवति। राजा इत्युक्ते क्षत्रियः इत्यभिप्रायः एकः वर्तते, क्षत्रियो भवेत् सः। अनन्तरम् इत्युक्ते क्षत्रियः क्षत्रियः इति चातुर्वर्ण्याभिप्रायेण इत्येव अभिप्रायः तत्र, चातुर्वर्ण्याभिप्रायेण चातुर्वर्ण्यान्तर्गतः क्षत्रियः सः। अनन्तरं क्षत्रियः इत्येतावता कर्तुं न शक्यते, राजसूये अधिकारो नास्ति, किन्तु चक्रवर्ती भवेत्, चक्रवर्तित्वम् अपेक्षते। तस्मात् इदानीम् अस्मिन् काले कश्चित् चक्रवर्ती न भवति, तस्मात् राजसूये अधिकारः कस्यापि न भवति। रोरि इति सूत्रेण दीर्घसिद्धिः इति, स्वराज्यम् इत्यत्र स्वर् राज्यम् इति स्थिते, रोरि इति सूत्रेण दीर्घसिद्धिः इति, स्वराज्यम् इति अन्ताराष्ट्रम् इतिवत् ढलोपे पूर्वस्य दीर्घोणः इत्यादि प्रक्रिया। शब्दस्तु सिद्ध साधयितुं शक्यते, किं तत्र वस्तुगत्या विवक्षितम् इत्यादिकं बहुत्र अस्माभिः न ज्ञायते, तद्विषये वेदो न वदति। वस्तुगत्या कर्मकाण्डे कुत्रापि वाक्यं स्वर्गप्रतिपादकं नास्त्येव। तत्र कर्मकाण्डे यद्यदपेक्षितं तत् बहवः अंशाः उपनिषद्वाक्येभ्यो ज्ञायते।
स्वर्ग विषये गमनम् इत्यादिकं बहुभवति खलु। तत्र मार्गः तत्र स्वर्गादरेपेक्षया अन्ये लोकाः के भवन्ति, तत्र गमनमार्गः अर्चिरादिमार्गः इत्यादि बहुविधं, तत्र पापक्षयः कथं भवति, पापक्षयानन्तरं तस्य कथम् अधोमार्ग अधोगतिः कथं कीदृशी इत्यादि विषये सर्वोऽपि विचारः कुत्र भवति इत्युक्ते उपनिषत्सु भवति। तद्विषयकः विचारः ब्रह्मसूत्रेषु तृतीयाध्याये उपलभ्यते। जन्म लोकान्तरगतिविषये यद्यदस्माभिर्ज्ञातव्यं तत्सर्वम् उपनिषत्सु वर्तते। तस्मात् उपनिषद्वाक्यार्थविचारार्थम् उत्तरमीमांसा प्रवृत्ता इति कृत्वा पूर्वमीमांसया अपेक्षितं शेषम् उत्तरमीमांसया पूर्यते इति वर्तते। उत्तरमीमांसया अपेक्षितः कश्चन शेषः पूर्वमीमांसया पूर्यते इत्यपि अस्ति, तद्विषये अनन्तरं वदिष्यामि। इदानीं स्वाराज्यकामना कस्यचित् वर्तते इत्येतावन्मात्रेण सः अधिकारी न भवति, किन्तु राज्ञः सतः स्वाराज्यकामस्य तत्र अधिकारी इति ज्ञायते। कुतः? अन्यथा राजा इति विशेषणं व्यर्थं स्यात्। तदेव उच्यते, अत एव राजा राजसूयेन स्वाराज्यकामो यजेत इत्यनेन विधिवाक्येन स्वाराज्यमुद्दिश्य विदधता अपि, विधिवाक्यं स्वाराज्यमुद्दिश्य कर्म विदधाति, तथापि स्वाराज्यकाममात्रस्य तत्फलभोक्तृत्वं न प्रतिपाद्यते। स्वाराज्यकामो भवति इत्येतावन्मात्रेण तस्य फलं भवति इति न प्रतिपाद्यते, किन्तु राज्ञः सतः स्वाराज्यकामस्य, राजापि सः भवेत्, तदपि सामान्यराजानां चक्रवर्ती भवेत्, तादृशस्यैव अधिकारः इति रामायणादिषु दृश्यते। राजत्वस्याप्यधिकारिविशेषणत्वेन श्रवणात् इति, क्वचित्तु पुरुषविशेषणत्वेन अश्रुतमप्यधिकारिविशेषणम् इति, पुरुषस्य विशेषणत्वेन नैव श्रुतं, तादृशमपि औत्सर्गिकम् अधिकारिविशेषणम् अस्ति। एतद्विषये मया पूर्वमेव उक्तमस्ति, यथा अध्ययनविधिसिद्धा विद्या क्रतुविधिनाम् अर्थज्ञानापेक्षणीयत्वेन अध्ययनसिद्धार्थज्ञानवन्तं प्रत्येव प्रवृत्ते। अध्ययनविधिसिद्धा विद्या, विद्या अध्ययनविधिसिद्धा विद्या नाम, विद्या नामकोऽर्थः अध्ययनविधिर्नाम स्वाध्यायोध्येतव्यः इति विधिः। तेन विधिना यादृशं वेदाध्ययनं विहितमस्ति तादृशवेदाध्ययन अनुष्ठानेन सम्पद्यमाना या विद्या, यत् ज्ञानं तत्तत्र अपेक्षते। कुतः तथा अपेक्षते इत्युक्ते क्रतुविधयः तादृशं विद्यावन्तं प्रत्येव प्रवर्तन्ते। क्रतुविधीनाम् अर्थज्ञानापेक्षणीयत्वेन अर्थज्ञानं तत्र अपेक्षते इति कृत्वा अध्ययनविधिसिद्ध अर्थज्ञानवन्तं प्रत्येव प्रवृत्ते। एवम् अग्निसाध्यकर्मसु आधानसिद्धा अग्निमत्ता। अग्निसाध्यानि यानि कर्माणि भवन्ति, सर्वाण्य अग्निसाध्यानि कर्माणि न, इदानीं सन्ध्यावन्दनं वर्तते तत्र अग्निसाध्यं कर्म नास्ति। अग्निसाध्येषु कर्मसु आधानसिद्धा अग्निमत्ता, त्रयदाग्निसिद्धिः अपेक्षते, आहिताग्नित्वम् अपेक्षते। अग्निसाध्यकर्मणाम् अग्न्यपेक्षत्वेन तद्विधीनाम् आधानसिद्ध अग्निमन्तं प्रत्येव प्रवृत्तेः, यतोहि ते विधयः आधानसिद्धम् अग्निमन्तं प्रति प्रवृत्तास्सन्तः कृतकृत्याः भवन्ति इति कृत्वा यस्य सविधे आधानसिद्धः अग्निर्नास्ति तं नैव कटाक्षते, तं प्रति न प्रवर्तते। किमर्थं सः द्रष्टव्यानेन? अन्यो नास्ति वा? एवञ्च अस्मान् नैव पश्यति सः आधानसिद्ध, यदि कश्चिदपि आधानसिद्धः अग्निमान् न भवितुमर्हति तर्हि आलोचयामः, तथा नास्ति खलु? आधानसिद्धः अग्निः कस्यचित् भवितुमर्हति, तं प्रति प्रवर्तमानस्सन् सत् प्रवर्तमानं सत् तद् वाक्यं सार्थकं भविष्यति। तस्मात् केनचित् तस्य अनुष्ठाता यदि सम्भाव्यते इदानीं काले वा पूर्वकाले वा, यथा इदानीं पश्यन्तु राजसूयविधिः इदानीमस्ति, इदानीं राजसूयस्य अनुष्ठानकरणे कश्चिदपि अधिकारी न भवति इति वसत्यं, जनास्तु किमपि कपटरूपेण कुर्युः तदन्यत्, वस्तुगत्या शास्त्रानुसारेण राजसूयस्य अधिकारी इदानीं नास्त्येव, तर्हि सः विधिः व्यर्थो जातः इति न। इदानीं नास्ति, गतकाले आसन् अधिकारिणः आसन्, तस्मात् कालत्रयमध्ये कस्मिंश्चित् काले तस्य अधिकारी यदि भवति तर्हि विधेः सार्थक्यमस्त्येव। यदा अधिकारो न भवति, अधिकारी कदापि नास्ति, तदानीं तद्विधय विधायकवाक्यानां अस्मिन् जन्मान्तरे वा भवितुमर्हति वा इति वक्तुं न शक्यते खलु। इतः परं अस्मिन् प्रपञ्चे तादृशो भवति वा इति अस्माभिः वक्तुं न शक्यते, नैव वक्तुं शक्यते। जन्मान्तरे का कथा इति वयं कथं ज्ञातुं प्रभवामः? धर्मस्य गहनागतिः एवञ्च
कस्मिंश्चित् काले इदं वाक्यं प्रवर्तितुम् अर्हति तावदा तस्य सार्थक्यं सिद्ध्यति। तद्विधायक वाक्यानां तु इदानीं कः तर्हि उपयोगः इत्युक्ते मया आरम्भे एव उक्तं तत् पठनेन अनुष्ठान उचितम् अनुष्ठानतुल्यं यद्यपि न भवति तथापि अनुष्ठानस्य यादृशं पुण्यं तद्वत् स्वल्पं पुण्यं तद् पठनेनापि भवति इति इत्यपि शास्त्रकारैः निरूपितमस्ति। सप्रमाणकं वेदविधिं पुरस्कृत्येव निरूपितमस्ति। अधिक तत् भागाध्ययनेन यदि कर्तुं न शक्नुयात् एवम् उच्यते खलु, तत्र यदि अशक्तोऽसि तर्हि इदं कुरु, तत्रापि यदि अशक्तोऽसि तर्हि इदं कुरु, तत्रापि अशक्तोऽसि इदं कुरु इति गीताकारो वदति खलु। तद्वत् एवं वर्तते, यथाशक्तिन्यायः यदा आश्रियते तदा सर्वं कर्म सर्वदा सर्वेण अनुष्ठातुं न शक्यते इति वेदोऽपि जानाति। तस्मात् अशक्तस्य इदं कर्तव्यं, तत्रापि अशक्तस्य इदं कर्तव्यम् इति रीति सर्वत्र अनुश्रियते इति कृत्वा यदि किमपि न शक्यते तर्हि तद्विधायकवाक्यपाठः विधायकवाक्यानाम् अर्थानुसन्धानं तेनापि सुकृतं भवति इति निरूप्यते। एवं श्रेयो हि ज्ञानमभ्यासात् इत्यादि गीतायां तदेव मया सूचितम्। एवञ्च साध्यकर्मणाम् अग्निसाध्यकर्मणाम् अग्निपेक्षत्वेन तद्विधीनाम् आधानसिद्ध अग्निमन्तं प्रत्येव प्रवृत्ते। एवं सामर्थ्यमपि आख्यातानाम् अर्थं ब्रुवतां शक्तिः सहकारिणी इति न्यायात् समर्थं प्रत्येव विधिप्रवृत्तेः। सामर्थ्यं सामर्थ्यं नाम अनुष्ठानसामर्थ्यम् इत्यर्थः। तत् शास्त्रीयं लौकिकञ्च अपेक्षते, अङ्गानां शरीरसामर्थ्यं तदपि अपेक्षते, तत्र व्ययीकरणाय आर्थिकं सामर्थ्यं तदपि अपेक्षते। एतत् सर्वं लौकिकं सामर्थ्यं, शास्त्रीयञ्च सामर्थ्यम् अपेक्षते। एवञ्च सर्वविधं सामर्थ्यं यस्य वर्तते तं प्रत्येव विधिप्रवर्तते। आख्यातानाम् अर्थं ब्रुवतां शक्तिस्सहकारिणी, यत् शक्यम् अनुष्ठातुं तद्विषये एव विधिर्भवति इति नियमः। यत् अशक्यं किमपि विधीयते सः अर्थवादः इत्यवगन्तव्यम्। तादृशविधिच्छायानि वचनानि अर्थवादरूपाणि बहूनि वेदे उपलभ्यन्ते। तत्र निर्णयः कृतः अयं विधिर्वा अर्थवादो वा इति निर्णयः क्रियते। इदम् अवश्यं निश्चितमस्ति, न कोऽपि विधिः तादृशो वर्तते यः कस्मिन्नपि काले केनापि अनुष्ठातुं न शक्यते। तादृशं न किमपि वेदेन वा वेदानुसारिणीषु स्मृतिषु वा विहितमस्ति। कदाचित् अस्मिन् काले न सम्भवति, तादृशं बहु उपलभ्यते। स्मृतिं पश्यामश्चेत् स्मृतीनां दर्शनेन जनानां कोपः कुतः भवति, अस्मिन् काले अनुष्ठातुं न शक्यते इति। किं कुर्मः इति स्मृतिकाल कथं दूषयितुं शक्यते? कस्मिंश्चित् काले तादृशविधीनाम् अनुष्ठातारो भवन्ति, कस्यचित् कालस्य तद् योग्यं भवति। तस्मिन् काले जनान् अनुष्ठापयति स्मृतिः, तावता स्मृतिश्चरितार्था अभूत्। अस्मिन् काले न शक्यते वा माभूत्, तावता वाक्यस्य कथं वैयर्थ्यं भवति इत्यवगन्तव्यम्। एवं तत्र श्रद्धा अपेक्षते इति। एवञ्च आख्यातानाम् अर्थं ब्रुवतां शक्तिस्सहकारिणी, आख्यातं किं वदति? प्रयत्नं बोधयति। आख्यातः अर्थं वदति इत्युक्ते आख्यातस्य अर्थः कः? आर्थीभावना। एवञ्च आर्थीभावनां खलु वदति आख्यातप्रत्ययः। आर्थीभावना किं विषयिणी भवति? इदानीं स्वर्गविषयिणी आर्थीभावना, स्वर्गविषयिणी न, यागविषयिणी आर्थीभावना। चन्द्रानयनविषयिणी आर्थीभावना भवति वा? चन्द्रमानय इति काचन कश्चन विधिः भवति वा? न भवति। तस्य अनुष्ठाने कोऽपि समर्थो न भवति। अत एव तादृशस्थले विधीनां तात्पर्यं विस्तरेण निरूप्यते। सहस्रसंवत्सरयज्ञः इति कश्चन यज्ञो विहितः। सहस्रसंवत्सरयज्ञः कोऽयं यज्ञः? सहस्रसंवत्सरपर्यन्तं कश्चित् कर्तुं प्रभवति वा इति विचारः कृतः। षष्ठाध्याये अष्टमे पादे सः विचारः उपलभ्यते, सहस्रसंवत्सरयज्ञः इति। तत्र तात्पर्यं निरूपितम् अर्थवादादिवा निरूपणेन, महदाश्रमेण तत्र अष्टौ कल्पाः पूर्वपक्षाः, अष्टौ कल्पाः निरूपिताः, अष्टौ पक्षाः निरूपिताः। सप्तपक्षाः पूर्वपक्षत्वेन परित्यज्य अष्टमपक्षः कथं निरूपितः इत्युक्ते सहस्रसंवत्सरप्रतिमा वै रात्रयः इत्यादि अर्थवादानुसारेण तत्र सहस्रं दिनानि उच्यन्ते। संवत्सरशब्दः तत्र दिनपरः, लक्षणया दिनपरोग्राह्यः इति निश्चितमस्ति। एवञ्च सर्वत्रापि लौकिकन्यायम् अनुसृत्य लोकविरोधं परित्यज्यैव अर्थो निर्णीयमानो दृश्यते शास्त्रेषु इति रीत्या। तत्र कारणं किम् इत्युक्ते यत् नैव शक्यते अनुष्ठातुं, यत् नैव सम्भावयितुं शक्यते, तादृशे विषये विधिः क्वापि न प्रवर्तते
तथा यथा विधीनां तात्पर्यं स्यात् तत्रत्यानां अर्थवादानां वा कथानां वा यथा तात्पर्यं नस्य तात्पर्यं लभ्येत तद्रीत्या कथं चिन्तनीयम् इत्ययं बुद्धिसंस्कारः शास्त्राध्ययनेन भविष्यति तथैव न्यायाः निरूप्यन्ते एतद् ग्रन्थपठनेन न्यायानां सञ्चारप्रक्रिया कीदृशी इत्येतत् सर्वं न अवगन्तुं शक्यम् अस्माभिः अत्र तु एतत् सर्वं वर्तते इत्युच्यते काश्चन संज्ञाः उच्यन्ते मया उक्तं खलु तावदेव अत्र उपलभ्यते इतः अभिप्रायं ज्ञात्वा अग्रे सर्वैः अध्येतव्यम् इत्येतावन्मात्रम् उच्यते इदानीम् एतावता विधिनिरूपणं जातम् इतः परं मन्त्रनिरूपणं कर्तव्यमस्ति वस्तुगत्या यदि समयो भवति तर्हि अनेके विधयः विधीनाम् इदानीं चातुर्विध्यमुक्तं ततः पूर्वं प्रकारान्तरेण चातुर्विध्यमुक्तम् इतः परं त्रैविध्यं वक्ष्यते तावन्मात्रं न इतोपि बहुविधाः विधयः निरूपयितुं शक्यन्ते शास्त्रेषु निरूपिताः तेषां सर्वेषां नाम्ना वा प्रदर्शनं शक्यते चेत् कर्तव्यम् इत्यहं चिन्तयामि पश्यामः अवकाशो भवति वा इति ग्रन्थस्तु अवश्यं परिसमापनीयः ग्रन्थं परिसमाप्य यदि अवकाशो भवति दिनत्रयं वा यदि अवकाशो लभ्येत तर्हि परिसमापनदिनात् पूर्वं वयम् उपपादयितुं शक्नुमः तेन समग्रतया शास्त्रे प्रवेशः श्रोतॄणां यथा स्यात् तथा यतनीयम् इति चिन्त्यते समयकः इदानीं प्रायेण जातम् एकम् अल्पम् अंशमुक्त्वा अहं विरमामि वयमिदानीं विनियोगविधेः सहकारीभूतानि षट् प्रमाणानि निरूपितवन्तः एवं प्रयोगविधेः सहकारीभूतान्यपि षट् प्रमाणानि निरूपितवन्तः तत्र विनियोगविधेः सहकारीभूतानि किं प्रमाणानि किं कुर्वन्ति इत्युक्ते अङ्गाङ्गिभावनिश्चयाय उपकारं कुर्वन्ति एवमेव प्रयोगविधेः सहकारीभूतानि प्रमाणानि किं कुर्वन्ति इत्युक्ते अनुष्ठानक्रमनिश्चयाय उपकारं कुर्वन्ति एवमेव उत्पत्तिविधेरपि सहकारीभूतानि षट् प्रमाणानि भवन्ति इति निरूपयितुं शक्यते यद्यपि अस्मिन् ग्रन्थे न निरूपितं तथापि तादृशं निरूपणं सम्भवति इत्यहं प्रतिपादयामि तत्र उत्पत्तिविधिः किं करोति इति प्रथमतः स्मर्तव्यम् उत्पत्तिविधिः कर्मस्वरूपं बोधयति इति वक्तव्यम् इति खलु लक्षणमुक्तं कर्मस्वरूपबोधको विधिः उत्पत्तिविधिः कर्मस्वरूपज्ञानं नाम किम् इत्युक्ते कस्यचित् पदार्थस्य स्वरूपं ज्ञायते इत्यस्य कोऽर्थः को नाम गजः इति कश्चित् जानाति इत्यस्य कः अभिप्रायः गजस्य स्वरूपं दृष्ट्वा सः ज्ञातुं प्रभवति अयम् अश्वो न अयं गौर्न अयम् अजो न इत्येवं सर्वेभ्यः इतरेभ्यः पदार्थेभ्यः विवेकेन ज्ञानमेव स्वरूपज्ञानं नाम एवञ्च इतरवैलक्षण्येन यज्ज्ञानं तदेव किल स्वरूपज्ञानं नाम तर्हि तत्र स्वरूपज्ञानाय कानिचित् प्रमाणानि अपेक्षन्ते इमानि प्रमाणानि पूर्वमीमांसायां द्वितीये अध्याये निरूप्यन्ते तानि कर्मभेदकप्रमाणानि इत्युच्यन्ते कर्मभेदकप्रमाणानि यैः प्रमाणैः कर्मणां परस्परभेदो निश्चेतुं शक्यते तानि प्रमाणानि कर्मभेदकप्रमाणानि इत्युक्ते इदं वाक्यं नूतनस्य कस्यचित् कर्मणः विधायकम् इति निश्चेतव्यं किल तदानीमेव सः उत्पत्तिविधिः इति निश्चेतुं शक्यते तर्हि कस्यचित् विधेः उत्पत्तिविधित्वं कदा निश्चेतव्यं भवति अनेन कर्मणा अनेन वाक्येन नूतनं किमपि कर्म विधीयते इति निश्चयः अपेक्षते तर्हि इदं नूतनं कर्म भिन्नं कर्म पूर्वं परिचितेभ्यः कर्मभ्यः विलक्षणम् इदं कर्मान्तरम् इति निश्चेतव्यं तदर्थं कर्मभेदकानां प्रमाणानां ज्ञानम् अपेक्षते कैः प्रमाणैः कर्मणोः भेदः ज्ञातुं शक्यते तेषाम् उपयोगः कर्तव्यः कानि तानि प्रमाणानि इति वदामि शब्दान्तरम् अभ्यासः गुणः संज्ञा प्रकरणान्तरं संख्या पुनः वदामि शब्दान्तरम् अभ्यासः गुणः संज्ञा प्रकरणान्तरं संख्या इमानि प्रमाणानि भवन्ति शब्दान्तरात् कर्मभेदः अत्यन्तं संक्षेपेण वदामि शब्दान्तरं नाम धात्वर्थभेदः धातुभेदो वा विधायकवाक्येषु धातुः भिन्नः भिन्नः प्रयुज्यते अथवा धात्वर्थः भिन्नः इति ज्ञायते उभयथापि कर्मभिन्नः भिन्नं कर्म इदम् इति ज्ञातुं शक्यते यथा
यजति जुहोति ददाति इत्युक्ते दानमन्यत होमहान्यः यागहान्यः इति ज्ञायते तावदेव इदमेकं प्रमाणम् एतत् सर्वत्र उत्सर्गापवादाः भवन्ति तत्तु ज्ञातव्यमेव परन्तु सामान्यतः इदं निरूपणीयं प्रमाणं तु इदमेव इदं प्रमाणं कुत्र कुत्र प्रवर्तते इति तु न्यायेन निर्णेतव्यं मीमांसाशास्त्रे किं क्रियते कश्चित् न्यायः व्युत्पाद्यते तावन्मात्रेण सः न्यायः सर्वत्र प्रवर्तते इति न तस्य न्यायस्य प्रवृत्तिस्थलं किं किम् इत्यपि अधिकरणेषु परीक्ष्यते तस्मादिदमेकं प्रमाणं भवति शब्दान्तरम् इति अन्यशब्दः शब्दान्तरं शब्दशब्देन धातुः गृह्यते तस्मात् धातुभेदेन कर्मभेदः निश्चेतुं शक्यते अनन्तरम् अभ्यासः अभ्यासो नाम अनन्यपरविधिपुनःश्रवणम् अभ्यासः इति अभ्यासस्य लक्षणम् अनन्यपरविधिपुनःश्रवणम् अभ्यासः यदा एक एव धातुः यद्यपि भवति परन्तु स एव पुनः पुनः आगच्छति तर्हि इदं कर्म भिन्नं भिन्नं कर्म इति ज्ञायते यथा पञ्चप्रयाजाः भिन्नकर्माणि भवन्ति तत् कथं निश्चीयते इत्युक्ते शब्दभेदेन अभ्यासेन निश्चीयते शब्दभेदेन न अभ्यासेन निश्चीयते विहितस्य पुनर्विधानं नापेक्षते इति न्यायः तर्हि समिधो यजति इत्यनेन कश्चन यागो विहितः इड् तनूनपादं यजति इत्यनेन अन्यो यागः विहितः यतोहि समित न यजति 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 इति पुनः पुनः श्रूयते तर्हि एकस्यैव विधानार्थं पुनः पुनः यजतेः प्रयोगो नापेक्षते अपेक्ष्येत कदाचित् तमेव अनूद्य अन्यस्य विधानाय अत एव अनन्यपरत्वं निश्चेतव्यं तस्मात् अनन्यपरविधिपुनःश्रवणम् इत्युक्तम् एवञ्च पुनःश्रवणमात्रेण कर्मभेदो न निश्चेतुं शक्यते परन्तु अनन्यपरविधिपुनःश्रवणेन इति निश्चयः तत्र व्याख्यानम् अधिकं कर्तुम् अवकाशो नास्ति अग्रे गच्छामि अनन्तरं गुणात् कर्मभेदः गुणः नाम किञ्चित् द्रव्यं वा देवता वा इत्यादि तत्र उत्पत्तिविधौ कश्चन गुणः श्रुतश्चेत् पुनः तत्र गुणान्तरं विधातुं न शक्यते तस्मात् यदा गुणान्तरं विधीयते द्रव्यभेदः देवताभेदः इत्यादिकं यदा भवति तदा कर्मान्तरम् इति निश्चीयते इति तप्ते पयसि दध्यान इति सा वैश्वदेव्यामीक्षा वाजिभ्यो वाजिनम् इत्यत्र वाजिभ्यो वाजिनम् इति वाक्येन कर्मान्तरं विधीयते इति अनेन न्यायेनैव निश्चितमस्ति अयं गुणात् कर्मभेदः इत्युच्यते अनन्तरं संज्ञया कर्मभेदः यदा विधायकवाक्ये भिन्ना भिन्ना संज्ञा श्रूयते तदानीं प्रथमतः सा संज्ञैवा इति निश्चयः कर्तव्यः तदर्थमेव अग्रे नामधेयनिरूपणं क्रियते किञ्चित् पदं नामधेयं वा न वा इति निश्चेतव्यं खलु यदा नामधेयम् इति निश्चितं भवति तर्हि इदं कर्मान्तरम् इत्यवश्यं वक्तुं शक्यते ज्योतिष्टोमशब्दः अन्यः दर्शपूर्णमासशब्दः अन्यः एवं च ज्योतिष्टोमः इति संज्ञा वर्तते खलु तस्मात् दर्शपूर्णमासयागापेक्षया ज्योतिष्टोमयागः अन्यः इति वक्तुं शक्यते संज्ञया कर्मभेदः अनन्तरं प्रकरणान्तरात् कर्मभेदः प्रकरणान्तरम् अन्यत् प्रकरणं प्रकरणान्तरम् यदा विधिवाक्यं समानमिव दृश्यते परन्तु प्रकरणान्तरे भवति तदानीं तत् कर्मान्तरम् इति निश्चीयते तस्य प्रसिद्धम् उदाहरणं कौण्डपायिनाम् अयने अग्निहोत्रं जुहोति इति श्रुतं कौण्डपायिनाम् अयनम् इत्येकं सत्रं तस्मिन् सत्रयागे तस्य प्रकरणे अग्निहोत्रं जुहोति इत्येकं वाक्यं मासमग्निहोत्रं जुहोति इत्येकं वाक्यं श्रुतम् अत्र मासाग्निहोत्रम् इत्युच्यते इदम् अग्निहोत्रम् अस्माकं प्रसिद्धं नित्याग्निहोत्रं न इदं कर्मान्तरम् इति निश्चितं तत् कस्मात् कारणात् इत्युक्ते प्रकरणान्तरम् इति प्रमाणम् एतस्य सर्वस्यापि परिष्कृतं रूपमस्ति तच्च इदानीं बोधयितुं न शक्यते अवकाशो नास्ति इति कृत्वा अहं केवलं सूचनमात्रं दीयते मया अनन्तरं सङ्ख्यया कर्मभेदः निश्चीयते सङ्ख्यया कर्मभेदः इत्युक्ते तिस्र आहुतिर्जुहोति इत्यादिस्थले तिस्र आहुतिर्जुहोति इत्येवम् इमाः आहुतयः भिन्ना इति तिस्रः इति सङ्ख्या श्रूयते एवञ्च त्रित्वसङ्ख्या विशिष्टाः विशिष्टा इयम् आहुतिः एका न भवति तस्मात् तत्र वैजात्यं ज्ञायते इत्येवं कर्मणां भेदः एवम् एवम् एतैः अवगन्तव्यः तथा च एतैः षट् एतेषु षट्सु प्रमाणेषु अन्यतमेन प्रमाणेन भेदं निश्चित्य अनन्तरं तस्य कर्मणः विधानाय उत्पत्तिविधिः प्रवर्तते इति वक्तव्यं तस्मात् इमानि उत्पत्तिविधिसहकारीभूतानि षट् प्रमाणानि इति वक्तुं शक्यते इत्येतावन्मात्रम् उक्त्वा इदानीं
मया परिसमाप्यते अद्य तत्र एकं सूचनं वर्तते श्वः पाठो न भवति अहम् अन्यत्र मया याने आरोढव्यम् अस्मिन् समये तस्मात् श्वः पाठो न भवति परश्वः अनुवर्तयिष्यामः परश्वः मिलामः राम